गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। वृत्तद्धितसमासाश्च सूत्रं समाप्तमस्ति। अग्रिमः विचारः लिङ्गविशिष्टपरिभाषाविचारः। प्रत्ययः इति सूत्रम् उक्त्वा प्रत्ययः परश्च तस्य व्याख्यानं पुनर्मयां किमपि न कृतं, यथा मूले यावदस्ति तावानेव। लिंगविशिष्टस्यापि प्रातिपदिकग्रहणे लिंगविशिष्टस्यापि ग्रहणं लिंगबोधकप्रत्ययविशिष्टस्यापि इत्यर्थः। परिभाषायाः प्रयोजनं तु अयस्कुम्भी अतः कृकमी इति सत्वं तद्धि कंसादिषु उत्तरपदेषु धीयते। किंच कुमारी माजष्टे कुमारयति नाविष्ठवदिति त्रिलोकः। तत्र लिंगविशिष्टपरिभाषायाः विषयता कौमुद्यां किमर्थमानीता इति स्मर्यते वा? ज्ञां प्रातिपदिकात् यन्तादावन्तात् प्रातिपदिकात् च आपादसमाप्ते आपञ्चमपरिसमाप्ते रसिकारः। परिभाषायाः कः अवसरः? परिभाषा किमर्थं स्मृता इति तत्र ज्ञापग्रहणं मास्तु इत्यस्य तस्य प्रयोजनं किञ्चित् वक्तव्यम् इति उक्त्वा लिङ्गविशिष्टपरिभाषैव सिद्धे ज्ञापग्रहणम् इति ज्ञापग्रहणयोः प्रयोजनं वक्तुम् इयं मध्ये इयं परिभाषा आनीता। लिङ्गबोधकप्रत्ययविशिष्टस्यापि इति अत्र परिभाषार्थः संक्षेपतः ज्ञातव्यः। यद्यपि स्वयं परिभाषेन्दुशेखरे अस्य अर्थः विवृतः, परिभाषायाः अर्थः विवृतः, सः अर्थः दीक्षितस्यापि सम्मतः इति अनेन उदाहरणेन ज्ञायते। परिभाषेन्दुशेखरे अस्य अर्थः कथम् उक्तः? प्रातिपदिकत्वा तद्व्याप्य अन्यतरधर्मावच्छिन्ने उद्देश्यता के विधौ इदं प्रवर्तते इति व्यवस्थापितं। प्रातिपदिकत्वा तद्व्याप्यधर्माणां लिङ्गप्रत्ययविशिष्टे अतिदेशात्। इयम् आदिदेशिकी परिभाषा। इदं यत्र ज्ञन्तम् आवन्तं च वर्तते तत्र अनेन प्रातिपदिकत्वम् न प्रातिपदिकत्वम् अधिदिश्यते, नापि तद्व्याप्याः धर्माः यत्र तद्व्याप्याः प्रातिपदिकत्वव्याप्यधर्मपुरस्कारेण अथवा प्रातिपदिकत्वरूप धर्मपुरस्कारेण यानि यानि कार्याणि विहितानि तानि ज्ञन्ते लिङ्गबोधकप्रत्ययविशिष्टेपि भवन्ति इत्युच्यते। अनया परिभाषया कुत्रापि रमा शब्दः अस्ति खलु, रमा इति शब्दः, गौरी इति शब्दः, तस्य प्रातिपदिकत्वं तु नोच्यते। तत्र तस्य अनयोः शब्दयोः प्रातिपदिकत्वाभावेपि तत् कार्यं भवति इति उच्यते। अयम् अंशः तमंशं सः अंशः प्रकृतग्रन्थपठनेन अवगम्यते। प्राचीनास्तु किं व्यवहरन्ति इत्युक्तौ अनया परिभाषया प्रातिपदिकत्वमेव अधिदिश्यते। सत्यां प्रातिपदिकसंज्ञायां कार्याणि स्वतः सिद्ध्यन्ति इति, परन्तु तत् नापेक्षते। कुतः? अतिदेशानाम् अयं स्वभावः। किं कार्यादिदेशः साक्षात् केवलं स्थानिवत्सूत्रविषये एव अस्माकं तथा स्थितिः। स्थानिवत्सूत्रं मुक्त्वा इतरेषु यत्र अतिदेशः उच्यते सतिसम्भवे कार्यादिदेशे एव आलोचनीयः। कार्यादिदेशः नाम साक्षात् अतएव कर्मवत्कर्मणा तुल्यक्रियः इति कौमुदीं स्मरन्ति वा? उत्तरार्धकौमुदीं कर्मवत्कर्मणा तुल्यक्रियः इति कर्मवद्भावादिः। कर्मवद्भावादिना साक्षात् किं क्रियते? साक्षात् आत्मनेपदादिकं तेनैव विधीयते। कर्मवद्भावः इत्युक्तौ यग आत्मनेपदादिनिष्ठवद्भावादिः तेनैव सूत्रेण भवति इति। अतः सतिसम्भवे अस्माभिः कार्यादिदेशे एव स्वीकर्तव्यः इति शास्त्रस्य प्राथमिको निर्णयः। इति कृत्वा कार्यादिदेशे बाधनमस्ति चेदेव शास्त्रादिदेशः। स्थानिवत्सूत्रे कश्चन क्लेशः आगतः इति कृत्वा तत्र तु तत्तन्निमित्तानां तत्रापि कार्यादिदेशे एव। अत एव तत्र ग्रन्थकारेण शेखरकारेण भाष्यकारेण एवं बहु चातुर्यं प्रदर्शितं। तत्र किं कृतं? शास्त्रादिदेशः कार्यादिदेशयोर्भेदो नास्ति इति प्रथमं व्यवस्थाप्य तत् कार्यादिदेशस्य प्राधान्यं यथा न भज्येत तथा व्यवस्थां कृत्वैव शास्त्रादिदेशं कल्पितवन्तः। तत्र व्यवस्था अन्या। सामान्यतः अस्माभिः किं कर्तव्यं? कार्यादिदेशः एव कर्तव्यः। अतः
इदानीम् अनया परिभाषया प्रातिपदिकत्वम् अतिदिश्य अनन्तरं कार्यं क्रियते चेत् गौरवमिति कृत्वा अनयैव परिभाषया यत्र प्रातिपदिकत्व तद्व्याप्य अन्यतरधर्मपुरस्कारेण यानि यानि कार्याणि प्रवृत्तानि तानि कार्याणि अस्मादेव अस्याः परिभाषायाः एव भवन्ति इति कल्पनीयमस्ति। तदर्थं द्वयम् उदाहरणद्वयं ग्रन्थकारः सूचयति। अतः कृकमि इति सत्वं तत् स्वयमेव विवृणोति। तद्धि कंसादिषु उत्तरपदेषु विधीयते। अत्र विवरणस्य अपेक्षा अस्ति वा? कश्चित् भवत्सु कश्चन विवृणुयात् वा? कंसादिषु उत्तरपदेषु विधीयते। अयस्कुम्भी इत्यत्र अयस्कुम्भी इत्युदाहरणं वदति इत्यस्य अर्थः गृहीतः। ग्रन्थकारः पङ्क्तिं पठित्वा भवन्तेव अर्थं वदन्तु इति वदामि। अतः कृकमि कंस कुंभ पात्र कुशाकर्णीश्वरव्ययस्य इति सूत्रेण कस्मिन् परे सत्वं विहितमस्ति? अकारान्त अकारस्य कुंभ शब्दे परे। उदाहरणं किं दत्तं? कुंभी इति दत्तम्। अयस्कुंभी। यदीयं परिभाषा न स्यात् तर्हि किं स्यात्? कुंभशब्दे विहितं कार्यं, कुंभशब्दे परे विहितं कार्यं कुंभी शब्दे परे न स्यात्। कुंभशब्दः अन्यः, कुंभी शब्दश्च अन्यः इति कृत्वा कुंभी शब्दे परे इदं कार्यं न स्यात् इति कृत्वा कुंभशब्दे परे विहितं सत्वं कुंभी शब्दे परेपि यथा स्यात् इत्येतदर्थम् इयं परिभाषा आरब्धा। इदं प्रातिपदिकसामान्यग्रहणं वा प्रातिपदिकविशेषग्रहणं वा? विशेषग्रहणम् इति। इदं प्रातिपदिकसामान्यग्रहणस्य उदाहरणं वदति। कुमारीम् आचष्टे कुमारयति। तत्र नाविष्ठवद्भावः इति प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति सूत्रेण प्रातिपदिकसामान्यात् क्विप्रत्ययः उक्तः। तस्मिन् क्विप्रत्यये परे इष्ठवद्भावश्च उक्तः। प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति। इदानीम् इदं प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति प्रातिपदिकत्वरूप धर्मपुरस्कारेण प्रवृत्तं कार्यं। तर्हि इदं सामान्यं वा विशेषं वा? विशेषो वा? अतः सामान्यस्य एकम् उदाहरणं दत्तं। कुमारीम् आचष्टे इत्यर्थे आचष्टे तत्करोति तदाचष्टे इत्यर्थः तस्मिन्नपि सूत्रे तस्मिन्नपि वार्तिके अनुवर्तते। प्रातिपदिकात् धात्वर्थः, यद्यपि धात्वर्थः इति सामान्यतः निर्दिष्टः अस्ति, परन्तु तत्करोति धात्वर्थोऽपि तत्करोति तदाचष्टे इत्येव स्वीकर्तव्यमिति उत्तरकौमुद्यामेव व्यवस्थापितं। धात्वर्थे नाम धात्वर्थ सामान्यं पर्यवस्यति, परन्तु तत्करोति तदाचष्टे इति योजनीयं। तदा अतः प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति सूत्रेण क्विप्रत्यये तत्र तेनैव वार्तिकेन इष्ठवद्भावश्च तेन सूत्रेण। इदानीं तद् कुमारशब्दस्य प्रातिपदिक इदानीं कुमारी इत्यस्य प्रातिपदिकत्वपुरस्कारेण प्रयुक्तं कार्यं यदि न स्यात् तर्हि कुमारीम् आत्मनः इच्छति अथवा कुमारीम् आचष्टे, कुमारीं प्रति आचष्टे इत्यर्थे तत्र प्रत्ययो न स्यात्। कुतः? कुमारी शब्दस्य प्रातिपदिकत्वमेव नास्ति। अनया परिभाषया तु कुमारी शब्देपि प्रातिपदिकत्वधर्मपुरस्कारेण प्रयुक्तं कार्यं भवति इति कृत्वा अत्रापि सः क्विप्रत्ययः भवति। क्विप्रत्यये सति इष्ठवद्भावश्च भवति। इष्ठवद्भावेन कुमारयति न कुमारयति इत्याह। कुमारी कुमारी क्विप्, क्विपः सर्वलोपी। इदानीं नाविष्ठवद्भावेन टिलोपः। टिलोपो नाम कुमारी इत्यत्र इकारलोपः। इकारलोपे कुमार, अयं पुमद्भावो नास्ति। कुमारी इत्यत्र इष्ठवद् उत्तरकृदन्ते भवतां परिचयः भवतां मुखात् ज्ञायते। उत्तरकृदन्ते उत्तर कौमुद्यां भवतां परिचयः न्यूनः अस्ति इति। प्रातिपदिकात् धात्वा इदं तत्र आगच्छति, सन्नन्तप्रकरणे आगच्छति। किं न इष्ठवद्भावः इति। वार्तिकं वार्तिकं प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति। अतएव नाविष्ठवत् धात्वर्थे एवमपि कुर्वन्तु।
प्रातिपदिकात् बहुलमिष्ठवच्च इत्यपि कर्तुं शक्यते तत्करोति तथा चष्टे इत्यपि उभयमपि तत्करोति तथा चष्टे इत्यपि प्रातिपदिकसामान्ये भवति इति कृत्वा तेन सूत्रेण तु णिच् भवति तेन सूत्रेण तु णिच् भवति तदेव स्वीकुर्वन्तु मया अग्रिमम् उक्तं यामिने आचारे क्विबपि फलम् इति उक्तं तद् क्विब् इति प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति क्विब् विषये तत्करोति तथा चष्टे इति णिच् प्रत्ययः तेन सूत्रेण णिच् प्रत्यये कृते कुमारी इति वर्तते अत्र णिचि परे इष्टवद्भावे सति इष्टवद्भावः ज्ञायते वा तुरिष्ठे मे यस्सु इत्यनेन इष्ठन् प्रत्यये परे टेर् लोपो भवति टेः इति सूत्रमेव टेः इति टेर् लोपः स्यात् इष्ठे मे यस्सु इष्ठन् प्रत्यये परे टेः लोपो भवति इयान् प्रेष्ठः श्रेष्ठः इत्यादि शब्दाः सन्ति खलु प्रेष्ठः श्रेष्ठः इत्यादि शब्दाः इष्ठन् प्रत्ययान्ताः तस्मिन् इष्ठन् प्रत्यये परे टेः लोपः उक्तः नि इति प्रत्ययः यः अस्ति खलु सः णिः इष्ठवद् भवति तस्यापि अतिदेशः क्रियते णिः इति प्रत्ययः इष्ठवद्भावं लभते इत्यर्थः नाम णिच् प्रत्यये परे इष्ठन् प्रत्यये परे यानि कार्याणि तानि कार्याणि निप्रत्यये परेपि भवन्ति इति अनेन तत्करोति तथा चष्टे इत्यनेन अतिदेशः क्रियते न विष्णुवद्भावः इत्युच्यते अवगतं वा तथा णिच् प्रत्यये परे टेर् लोपो न भवति कदा भवति टेर् लोपः इष्ठन् प्रत्यये परे टेर् लोपो भवति परन्तु प्रकृते णिच् प्रत्ययः कृतः णिच् प्रत्यये परे टेर् लोपः कथम् इत्युक्तौ अयं णिच् प्रत्ययः एव इष्ठन् प्रत्ययः इति चिन्तनीयं यथा गोतोणित् इत्यनेन किं क्रियते कस्य णिद्वद्भावः सर्वनामस्थानस्य अणितः णिद्वद्भावः क्रियते तद्वत् अनिष्ठन् प्रत्ययः यः सः इष्टवद् भवति इत्युच्यते अत्र तु सप्तम्यर्थः स्वीकर्तव्यः इष्ठन् प्रत्यये परे यानि कार्याणि तानि कार्याणि अत्रापि भवन्ति इत्यर्थः इति योजनीयम् इदानीं प्रकृते किम् आयातं कुमारीम् इदानीं तत्करोति तथा चष्टे इति णिच् प्रत्ययोपि प्रातिपदिकात् भवति प्रातिपदिकोद्देश्यकं कार्यं कुमारशब्दस्य तु प्रातिपदिकत्वम् अस्ति कुमारी शब्दस्य तु प्रातिपदिकत्वं नास्ति परन्तु परिभाषा सहकारेण कुमारी शब्दादपि इदानीं णिच् प्रत्यये उत्पन्ने तस्मिन् णिच् प्रत्यये सति इष्टवद्भावः सिद्ध्यति इष्टवद्भावे कुमारयति इति रूपं सिद्ध्यति अन्यथा इष्टं रूपं कुमारीम् आचष्टे कुमारयति इति कथं सिद्ध्यति प्रथमं तत्र णिचः उत्पत्तिरेव न स्यात् उत्पत्त येन केनापि प्रकारेण उत्पत्तौ सत्यामपि तिलोपो न स्यात् तिलोपस्तु इष्टवद्भावस्य खलु कार्यम् अतः तस्य प्रातिपदिकत्वस्य प्रयोजनं प्रत्योत्पत्तिर्न प्रत्योत्पत्त्यनन्तरम् इष्टवद्भावादिकमपि तेन इष्टसिद्धिः कुमारयति इति इष्टसिद्धिरपि प्रयोजनम् इति ग्रन्थकारः सूचयति इदं प्रातिपदिकसामान्यग्रहणे तद्विशेषग्रहणे च अत्र शब्दरत्ने यः अंशः उक्तः प्रायः अत्र उक्ते इदानीम् अस्माकं व्याख्यानेन शब्दरत्नं सर्वत्र यत्र विशेषः अस्ति तत् पृथक् पठनीयं यत्र मूलपङ्क्तेः योजनार्थं यथा पठनीयं तदा तदनुसारेणेव पठ्यते चेत् सौकर्यम् अत्र मूलपङ्क्त्या सह कोऽपि विरोधो नास्ति तस्य पश्यन्तु इदम् उपलक्षणं पुंवत्वस्य निलोपस्य च सामान्यग्रहणे पुंवत्वस्य प्रकृते पुंवद्भावो नास्ति परन्तु इदमस्ति इष्ठन् प्रत्यये परे पुंवद्भावोऽपि भवति प्रकृते तत् करणम् इष्ट अतएव तेन इष्टवद्भावः उक्तः इष्ठन् प्रत्यये परे विन्मतुबोर् लुगुक्तः तत्र विहितेषु कार्येषु पुंवद्भावोऽपि वर्तते कौमुदी पुस्तकमस्ति वा कौमुदी सम्पूर्णपुस्तकं तद् ददातु तत्र एका पङ्क्तिरस्ति प्रस्थस्फाद्यादेश इष्टवद्भावस्य एकं प्रयोजनं तत्र पुंवद्भावोऽपि अस्ति
अन्ते लिस्ट् अस्ति वा इदं सूत्राणां अत्र अस्ति तत्र स्थूलदूरयुव ह्रस्वक्षिप्रक्षुद्राणां यणादिपरं पूर्वस्य च गुणः प्रियस्थिरस्फिरोर्बहुलगुरुवृद्ध इत्यादि बहु बृहत् सूत्रं भवति तथितप्रकरणे तत्र इष्ठन् युवा तद्बहुन् विन्मतोर्लुको प्रशंसायां रूपो युवाल्पयोः करान्यतरस्याम् इत्यादि शब्दः इत्यादि प्रत्ययः उक्तः खलु तत्र ते सर्वे इष्टवद्भावे प्रकरणे सन्ति इमे यदा स्थूलदूर इत्यारभ्य कुत्सिते इति सूत्र तत्र बहुवचो मनुष्यनां नष्टज्वा इति पर्यन्तं ये यानि कार्याणि उक्तानि तानि सर्वाणि अत्र आगच्छन्ति तत्र पुमद्भावोऽपि अस्ति परन्तु प्रकृते तस्य लक्षणं नास्ति कदाचित् प्रातिपदिक अनेन अतिदेशेन किं भवति इत्युक्तौ पुमद्भावादिपि प्रयोजनम् अस्ति इष्टवद्भावस्य प्रायः 12 कार्याणि उक्तानि 12 केवलं एकं प्रयोजनं न अतिदेशेन बहु प्रयोजनं वर्तते इति वक्तुं किं भवति इष्टवद्भावेन कदाचित् पुंवद्भावः नीलोपः विन्मतोर्लुक् लुक् इति बहूनि कार्याणि सिद्ध्यन्ति इति एतदर्थम् अत्र परिभाषायाः असाधारण बहु प्रयोजनं वर्तते इति वक्तुम् इदम् आरब्धम् अवगतं वा कुमारी माचष्टे कुमारयति नाविष्ठवदिति लोपः एवं यामिनयन्ति अहानि इत्यत्र आचारे क्विब यामिनयन्ति अहानि इत्यत्र आचारे क्विबपि बोध्यम् यामिनयन्ति यामिनीव आचरन्ति यामिनयन्ति अहानि इत्यत्र आचारे क्विब प्रत्ययः नाम तत्पर उक्तं खलु पूर्वोक्त वार्तिकम् अत्रापि अनुसन्धेयं तत्परतितदाचष्टे इति निच् प्रत्ययः इदानीं प्रातिपदिकार्थात्वर्थे बहुलमिष्टवच्च इत्यनेन क्विब प्रत्ययः इदं अयं क्विब प्रत्ययः प्रातिपदिक सामान्यतः क्विब प्रत्ययः धातुभ्यः भवति अयं क्विब प्रत्ययः प्रातिपदिकात् भवति इति विशेषः वार्तिककारेण सूत्रकारेण उक्तस्तु क्विब प्रत्ययः धातुभ्यः भवति वार्तिककारेण तु प्रातिपदिकसामान्यात् क्विब प्रत्ययः उक्तः परन्तु अयम् आचारार्थः यदा धातुभ्यः क्विब प्रत्ययः भवति सः क्विब प्रत्ययः कर्तरि भवति अत्र तु प्रातिपदिकात् जायमानः क्विब प्रत्ययः आचारार्थे भवति इत्यर्थः आचार नाम स इव यामिनीव आचरति आचारार्थे एव क्विब प्रत्ययो भवति इति विशेषः भवति इदानीम् इदम् एतावदेव उक्तं परिभाषा
परिभाषायाः प्रयोजनं यत्र प्रातिपदिकसामान्यग्रहणं यत्र च प्रातिपदिकविशेषग्रहणम् उभयत्रापि प्रवृत्तिर्यथा स्यात् इत्येतदर्थम्। एवं यामिनयन्ति अहानि इत्यत्र आचारे क्विपि बोध्यम्। भो अन्ते स्वयं किमर्थं भाषते पूर्वं प्रभृतिवान् अयं भवान् किमर्थं भाषते क्लास् मध्ये न भाषणीयं खलु। एवं यामिनयन्ति अहानि इत्यत्र आचारे क्विपि बोध्यं तरन्तु ज्ञाभ्यां प्राग् इति का पङ्क्तिः लिङ्गविशिष्टपरिभाषीय इव सिद्धे ज्ञापग्रहणं व्यर्थं सतु ज्ञापयति ज्ञाभ्यां तद्धितोत्पत्तिः ज्ञाभ्यां प्राग् मा भूत् ज्ञापन्तादेव तद्धितोत्पत्तिः यथा स्यात् ज्ञाभ्यां प्राग् मा भूत्। सः विचारः लभ्यते। यदि इदं ज्ञापकं न स्यात् तर्हि लोहिनिका आर्यका च सिद्ध्यति। तेन लोहिनिका आर्यका च सिद्ध्यति। यद् तस्य कोऽर्थः यदि एवं नोच्येत लिंगविशिष्ट तत्र ज्ञापग्रहणात् लोहितशब्दः लोहितशब्दात् वर्णादनुदात्तात् तोपधात्तो नः इति सूत्रेण तत्र ज्ञेप् तत्संयोगशिष्ट तकारस्य नत्वं च विधीयते। लोहिनी शब्द लोहितशब्दः स्त्रीलिङ्गे लोहिनी शब्दो भवति इति। इदानीं ञीप्रत्यय स्त्रीप्रत्ययः पूर्वं भवति वा अत्यन्तस्वार्थिकः कप्रत्ययः पूर्वं भवति वा इति शङ्कायां परत्वं यदा परत्वम् आलोच्यते किं स्यात् अन्तरङ्गत्वात् अन्तरङ्ग तत्र पूर्वापर्यम् अन्तरङ्गं सर्वम् आलोचनीयं। किं परं अन्तरङ्गत्वं परापेक्षया अन्तरङ्गं प्रबलम् इति कृत्वा किं स्यात् अन्तरङ्गत्वात् तद्धितप्रत्ययः पूर्वं स्यात्। कुतः अयम् अत्यन्तस्वार्थिकः कप्रत्ययः। कदा ञीप्रत्ययस्य तु द्योत्यः अर्थो वा अस्ति। ञीप्रत्ययस्य तु स्त्रीत्वरूपः अर्थः एकः विशेषः अस्ति। सोऽपि अर्थः यस्य नास्ति तद्धितप्रत्ययस्य सः ततोपि अन्तरङ्गः इति कृत्वा यथा लोहिनिका इत्यत्र यः कप्रत्ययः श्रूयते सः कप्रत्ययः अत्यन्तस्वार्थिकः। अत्यन्तस्वार्थिकः नाम अर्थ एव नास्ति इत्यर्थः। सः अतः अवश्यम् अन्तरङ्गः स्त्रीत्वापेक्षया अन्तरङ्गः इति कृत्वा पूर्वं तद्धितप्रत्यये जाते लोहितका इति जातम्। इदानीं लोहितका इति जाते अयम् अत्र तु वर्णादनुदात्तात् तोपधात्तो नः इति लोहितशब्दस्तु वर्णवाची। लोहितकशब्दः कथं वर्णवाची भवति इत्यभिप्रायेण तेन किं कृतम् इदानीं लोहितकी इदानीं लोहितकशब्दः तस्मात् स्त्रीत्वविवक्षा तु कर्तुं शक्यते। अत्यन्तस्वार्थिकः इति कृत्वा लोहितशब्दः लोहितकशब्दो जातः। लोहितकशब्दस्तु वर्णादनुदात्तात् तोपधत्वमपि गतं खलु। लोहिता इति वर्तते चेत् उपधायां तकारो वर्तते। इदानीं लोहितका इति जाते उपधायां तकारो नास्ति इति कृत्वा वर्णादनुदात्तात् तोपधात्तो नः वर्णवाचकत्वमपि गतम्। यद्यपि सार्थिकः प्रत्ययः शब्दान्तरं जातम् इति तत्र शब्दान्तरं भवति वा न वा इति विवादः स्यात्। कुतः अत्यन्तस्वार्थिके एव खलु इति। परन्तु अत्यन्तस्वार्थिकत्वेपि प्रसिद्धः लोहितशब्दः एव खलु वर्णवाचकत्वेन प्रसिद्धः भवतु। लोहितकशब्दोऽपि अत्यन्तस्वार्थिकः वर्णवाचकश्चेदपि सः तोपधो नास्ति इति कृत्वा सूत्रं न प्रवर्तेत। सूत्रस्य अप्रवृत्तौ किं स्यात् स्त्रीत्वविवक्षा तु कर्तुं शक्यते। स्त्रीत्वविवक्षायां टाप् स्यात्। टाप् कुतः भवति अजाद्यदष्टाप् अकारान्तत्वात् टाप् भवति। टापि सति प्रत्ययस्थात्कात् पूर्वस्यादैताप्यसुपः इति सूत्रेण इत्वे लोहितिका इत्येकमेव रूपं स्यात्। मम तु इष्यते लोहितिका इत्यनेन सह लोहिनिका इत्यपि रूपम् इष्यते। तच्च उक्ते ज्ञापके सत्ये एव सम्भवति। प्रथमं ङी प्रत्ययः कर्तव्यः। ङी प्रत्यये कृते लोहिनी इति शब्दः तेन तोपधः अस्ति इति कृत्वा लोहिनी। इदानीं कप् प्रत्ययः लोहिनी का केनः इति ह्रस्वः लोहिनिका लोहिनिका इत्यपि सिद्ध्यति। लोहितिका लोहिनिका इति रूपद्वयं सिद्ध्यति। यदि अन्तरङ्गत्वात् पूर्वमेव तद्धितप्रत्ययः स्यात् तर्हि एकमेव रूपं सिद्ध्येत्। रूपद्वयं तु न सिद्ध्येत् इति। अत्र
अत्रापि शब्दरत्नग्रन्थः पठनीयः। शब्दरत्नकारः सम्पूर्णं परिवर्त्य नापेक्षते, रूपद्वयं नापेक्षते, तत्र अपेक्षते चेदपि व्यवस्थान्तरं कर्तव्यम् इति वदति। परन्तु मनोरमा अत्र अहं किं वदामि, यत्र सम्पूर्णम् अनयोः मतं भिद्यते तत्र तु अवश्यं पठनीयं। यत्र तु मूलपङ्क्तेः समन्वयार्थं पठ्यते तद् इदानीमेव पठ्यते चेत् पर्याप्तम्। अवगतं खलु? इदानीम् अग्रिम अंशः इदानीम् एतत् पठनोत्तरम् अस्माकं मनोरमाग्रन्थः समाप्यते। अनन्तरं यत्र यत्र शेखरकार मनोरमाकारस्य शब्दरत्नकारस्य यत्र यत्र भेदः तम् अंशं तान् अंशान् श्वः स्पृशामः। इदानीं इतः मनोरमाकारः किं चिन्तयति, रूपद्वयम् इष्यते, लोहिनिका लोहितिका। इदं रूपद्वयं तदा एव सिद्ध्यति प्रथमं तद्धितप्रत्ययः मा भूत्, प्रथमं स्त्रीप्रत्ययः यथा स्यात्, ज्ञन्तात् तद्धितोत्पत्तिः यथा स्यात्, ज्ञाभ्यां प्राङ् मा भूत् इति अन्तरङ्गत्वम् अन्तरङ्गेऽपि अन्तरङ्गत्वाद् न भवेत्। इदानीं ज्ञापग्रहणसामर्थ्यात् अन्तरङ्गमपि कार्यं बाधते इत्यर्थः। इदानीं ग्रहणस्य सामर्थ्यमस्ति, नाम अन्तरङ्ग इदानीं सूत्रे ज्ञाग्रहणं किं करोति इत्युक्तौ अन्तरङ्गस्यापि प्रवृत्तिं प्रबाध्य बहिरङ्गमेव पूर्वं प्रवर्तते इति कल्पयति। बहिरङ्गोऽपि स्त्रीप्रत्यये एव पूर्वं प्रवर्तते, अनन्तरं तद्धितप्रत्ययः, तर्हि लोहिनिका इति। वर्णात् तनुदात्तात्तोपधात्तो नः इत्यस्य वैकल्पिकत्वात् तदभावे इदं सिद्धम्। यदा न क्रियते अन्यथा विकल्पः कथं सिद्ध्यति इति न प्रष्टव्यं, तत्तु सिद्ध्यति। लोहिनिका इति आर्यक, द्वितीयम् आर्यका, अत्रापि आर्यका आर्यिका। एतत् सूत्राभाव एतत् उक्तज्ञापकाभावे आर्यिका इत्येव एकमेव रूपं स्यात्। कथम्? आर्यशब्दः, तस्मात् तत्रापि अन्तरङ्गत्वात् अत्यन्तस्वार्थिकः कप्रत्ययः पूर्वं कर्तव्यः। स्त्रीप्रत्ययात् प्रागेव आर्यका इति जातम्। इदानीं स्त्रीत्वविवक्षायां टाप् प्रत्ययः आर्यका। इदानीं मम वस्तुतः का स्थितिः? उदीचामातस्थाने यकपूर्वायाः इति सूत्रेण पूर्वं मया टाप् क्रियते चेत् आर्याका केणः इति ह्रस्वे आर्यका। इदानीम् आतस्थानिकः आकारः वर्तते इति कृत्वा उदीचामातस्थाने यकपूर्वायाः इति सूत्रेण किं भवति? आतस्थानिकस्य अकारस्य विकल्पेन इत्थं सिद्ध्यति। उदीचामात अतः आर्यिका आर्यका इति रूपद्वयं सिद्ध्यति। यदि अन्तरङ्गत्वं पर्यालोच्य पूर्वमेव तद्धित स्त्रीप्रत्ययोत्पत्तेः प्रागेव मया तद्धितप्रत्ययः क्रियते चेत् आर्यका इति जातम्। इदानीं स्त्रीत्वविवक्षा कर्तव्या। प्रत्ययस्थात् आतस्थानिकः आकारो नास्ति इति कृत्वा पूर्वसूत्रमेव प्रवर्तते। नाम प्रत्ययस्थात् कात् पूर्वस्यादिदाप्यसुपः इति सूत्रेण नित्यमित्वं स्यात्। तस्मिन् सूत्रे आतस्थानिकः आकारः नापेक्षते। किं ककारात् पूर्वः अकारः अस्ति चेत् पर्याप्तं। तादृशी तु स्थितिः प्रकृते वर्तते इति कृत्वा आर्यिका इत्येव रूपं स्यात्। पक्षे आर्यका इति यद् रूपं तन्न सिद्ध्येत्। इदानीं मुक्ते ज्ञापके आर्यिका आर्यका इति रूपद्वयमपि इष्यते इति कृत्वा इदम् अवश्यम् एवं ज्ञापनीयम् इति। परन्तु तत्र व्याकरणशास्त्रस्य असाधारणप्रयोजनेषु इदमपि साहित्यादपि शब्दानां साधुत्वं ज्ञायते। समीचीनाः शब्दाः ज्ञातुं शक्यन्ते, परन्तु साहित्यात् एतादृशाः अंशाः न ज्ञातुं शक्यन्ते। आर्यिका इति शब्दः साधुर्वा आर्यका इति शब्दः साधुर्वा उभयं साधुर्वा, प्रणिदापयति प्रणिदापयति प्रणिदारयति, कुत्र नत्वं कर्तव्यं कुत्र इत्यादयः अनेकाः एतादृशाः अंशाः सन्ति खलु। शास्त्रमन्तरा इतरैः उपायैः ज्ञातुमेव न शक्यते। इतरैः उपायैः ज्ञातुं न शक्यन्ते ये अंशाः, तादृशेषु अयमेकः। उभयथापि प्रयोगः अस्ति खलु। उभयोः प्रयोगे उभयथा इदानीम् अग्रे शब्दरत्नकारः तदेव करोति, एकमेव रूपम् इति सः व्यवस्थां करोति, रूपद्वयं नास्त्येव इति वदति। इदानीं व्याख्यातॄणामेव एवं कलहः अस्ति चेत् लोकेन कथं निश्चयः भवति? साहित्यात् शब्दानां सौष्ठवं ज्ञेयात्, परन्तु इदं तु नास्ति। किं सर्वेषां शब्दानां साधुत्वज्ञानं तु व्याकरणशास्त्रमन्तरा नैव ज्ञायते। तेन लोहिनिका आर्यका अतएव लोहिनिका आर्यका च सिद्ध्यति, नाम विकल्प रूपद्वयं सिद्ध्यति इत्यर्थः। तथा हि स्वयम् उपपादयति। स्वार्थिकत्वेन अन्तरङ्गः परश्च
लोहितान् मणौ इति कणं कं ङीपं बाधेत ततो लोहितिका इत्येव स्याद् इष्यते तु उभयम् इदम् उक्तं मया स्वार्थिकत्वेन अन्तरङ्गः परश्च इदानीं यत्र अन्तरङ्गत्वम् उक्तं तत्र परत्वम् इति पुनः न वक्तव्यम् अभ्युच्चयमात्रम् इत्युच्यते नित्यत्वात् परत्वाच्च इति नित्यत्वम् उक्तं चेत् परत्वं किमर्थं वक्तव्यं नित्यत्वे उक्ते परापेक्षया नित्यत्वम् अस्ति चेत् तदोपि अभ्युच्चयः तेन PhD कृतम् MA अपि कृतम् इत्युच्यते चेत् तस्य किमपि बलं नास्ति खलु अपिशक्तेन स्वारस्य न लभ्यते अतः बहुत्र ग्रन्थकारेण तु उच्यते नित्यत्वाद् परत्वाच्च नित्यत्वादित्यनन्तरं परत्वाच्च इति किमर्थं वक्तव्यम् इत्युक्तौ परत्वमपि अस्ति नित्यत्वमपि अस्ति इति कथने अभ्युच्चयमात्रं नाम तत्र तथा अभिनिवेशमात्रं हेतुस्तु एक एव तत्रैव अन्तरङ्गः परश्च स्वार्थिकत्वेन अन्तरङ्गः परश्च लोहितान्मणौ इति कन् प्रत्ययः ङीपं बाधेत अयम् अत्यन्तस्वार्थिकः इति कृत्वा अन्तरङ्गः यत्र यैः सूत्रैः स्त्रीप्रत्ययाः विधीयन्ते तदपेक्षया लोहितान्मणौ इति सूत्रं परञ्च इति कृत्वा परेण लोहितान्मणौ इत्यनेन ङी प्रत्ययो बाध्येत ततः लोहितिका इत्येव स्याद् इष्यते तु उभयम् ङीग्रहण सामर्थ्यात् तु ञन्ताद् कनि रूपद्वयं सिद्धम् वर्णादनुदात्तादित्यस्य वैकल्पिकत्वात् इदं स्वीक्रियते चेत् कथं सिद्धम् इत्युक्तौ तत्र पूर्वं मया लोहिनी इति रूपं सम्पाद्यते कदाचित् सूत्रस्य असञ्चारे लोहितशब्दः यथा श्रुतमेव सिद्ध्यति इति आर्यशब्दात् तु नसामि वचने इत्यत्र ज्ञापयिष्यमाणः अत्यन्तस्वार्थिकोऽपि कन् आग्रहणसामर्थ्यात् पूर्वं न प्रवर्तते इदानीम् एका मध्ये अवान्तरशङ्का एका उत्थापिता लोहितशब्दात् कन् प्रत्ययो भवति इत्यत्र तु लोहितान्मणौ इति वाक्यं वर्तते तद्वाक्यवशात् अत्र अस्माभिः किं कृतं कन् प्रत्ययः अस्ति आर्यशब्दात् कन् प्रत्ययो भवति इत्यत्र प्रमाणमेव नास्ति सूत्रं नास्ति आर्यशब्दात् कन् प्रत्ययविधायकं सूत्रं वा वार्तिकं वा किमपि नास्ति इति कृत्वा अत्र अन्तरङ्गः कन् प्रत्ययः प्राप्नोति समासश्चेत् सामासिकः कब् वा किमपि वक्तुं शक्यते अत्र तु कन् क्रियते कन् प्रत्ययविधायकसूत्रमपेक्षते भवतात् अत्यन्तस्वार्थिकः कन् अपेक्षते यद्यपि कन् अस्ति इवे प्रतिकृतो इत्यस्मिन् प्रकरणे स्वार्थिकप्रकरणे कन् अस्ति तद् स्वार्थिकः न अत्यन्तस्वार्थिकः इति कृत्वा यः कन् प्रसिद्धः सः स्वार्थिकत्वेन प्रसिद्धः स्वार्थिक अत्यन्तस्वार्थिकयोर्भेदः अस्ति तद्धितप्रकरणे एव अवगन्तव्यं कः भेदः स्वार्थिक अत्यन्तस्वार्थिकयोः स्वार्थिकप्रत्ययानाम् अत्यन्तस्वार्थिकानाम् अयं भेदः कुत्साद्यर्थाः द्योत्यन्ते स्वार्थिकप्रत्ययेषु तर्हि द्योत्यत्वे वाच्यत्वे भेदो न स्यात् इति न चिन्तनीयं तदर्थमेव तेषां स्वार्थत्वे ते गणिताः किमर्थम् इत्युक्तौ स्वार्थः प्रकृतितो लिङ्गवचनानि नातिवर्तन्ते इति एकः नियमः अश्व इव आचरति अश्वकः अश्वः यस्याः प्रकृतेः अयं प्रत्ययः क्रियते विशिष्टमपि तल्लिङ्गकमेव भवति इत्येतद् वक्तुं ते स्वार्थिकप्रत्ययाः उच्यन्ते परन्तु तेन अर्थविशेष एव द्योत्यते उत्थितः अश्वः अश्वकः अयं कप्रत्ययः अयमपि कन् प्रत्ययः अयमपि स्वार्थिकः एव परन्तु अश्वशब्दात् भवता कृतं खलु इति कृत्वा विशिष्टोपि अश्वकः एव यदि अश्वाशब्दात् क्रियते चेत् प्रकृतेः यानि लिङ्गानि यानि वचनानि तान्येव तदेव लिङ्गं तदेव वचनं च तद्धितान्तस्यापि भवति इत्यमुम् अंशं बोधयितुं पाणिनिना इवे प्रतिकृतौ इत्यारभ्य एकं स्वार्थिकप्रकरणं निर्मितं वस्तुतः स्वार्थिकप्रकरणं न तत्र अवश्य अर्थविशेषः ज्ञायते नाम प्रकृतितः यः अर्थः अवगम्यते तदपेक्षया विलक्षणः अर्थः अवगम्यते परन्तु सः अंशः अस्माभिः प्रकृत्यंशे एव निवेश्यते इति तेन तत्र लिङ्गवचन व्यवस्था सिद्धिः तत्र फलम् अत्यन्तस्वार्थिकेषु तदपि नास्ति
तद्धितेषु अयं विभागः ज्ञातव्यः। यद्यपि स्वार्थिकप्रत्ययः उच्यते सामान्यवाचकवदेव वदन्ति। यत्र लिङ्गवचनव्यवस्था कर्तव्या तत्र अन्यादृशी व्यवस्था, सामान्यतः यत्र प्रत्ययो विधेयः तत्र विशेष्यानुसारेण लिङ्गम् इत्येतदर्थं पाणिनिनैव विभागः कृतः। अयं तु अत्यन्तस्वार्थिकः, परन्तु अत्यन्तस्वार्थिके विधायकं सूत्रं तु नास्ति इत्युक्तौ तदर्थं भवन्तः चिन्तां मा कुर्वन्तु। सामिवचने इत्यत्र ज्ञापयिष्यते। सामिवचने इत्यत्र तथितप्रकरणे ज्ञापित इदानीं ज्ञापयिष्यमाण नाम एतत् कौमुदी ग्रन्थानुसारेण तथित कौमुद्ये ग्रन्थे कौमुद्यामेव अस्ति। न सामिवचने इत्यनेन तत्र योगविभागादिकं कृत्वा कन्प्रत्ययः अन्यस्मिन्नपि अर्थे भवति इति किञ्चित् ज्ञापितं। तत्र प्रमाणं च दर्शितम्। अतः ज्ञापयिष्यमाण अत्यन्तस्वार्थिकोऽपि कन् एकः अस्ति। सः येभ्यः शब्देभ्यः अपेक्षते तेभ्यः सतिप्रयोगे सर्वत्र तत् कर्तुं शक्यते। तेन तत्र ज्ञापयिष्यमाण कन् आर्यशब्दात् भवति इति कृत्वा तस्यापि प्रसक्तिः। अन्यथा केवलं कन् सूत्रस्य प्राप्ति तस्मात् शब्दात् प्रत्ययस्य प्राप्तिर्वक्तव्या खलु। केन सूत्रेण कन् इत्युक्तौ सूत्रं किञ्चित् वक्तव्यं खलु। तदर्थं तेन व्यवस्था कृता। अग्रे अहं तथितप्रकरणे अस्य व्यवस्थां करिष्यामि। अत्यन्तस्वार्थिकोऽपि कन् आग्रहणसामर्थ्यात् पूर्वं न प्रवर्तते। तेन उदीचामादस्थाने एकपूर्वायाः इति इत्वविकल्पः सिद्ध्यति। एवं अतः इदं प्रकरणं सामान्यतः कन् प्रत्ययः अन्यस्मिन्नपि अर्थे अत्यन्तस्वार्थिकोऽपि कन् अस्ति इति ज्ञापयति। कथं ज्ञापयति इत्युक्तौ ग्रन्थकारः पृष्टव्यः। कथं ज्ञापयति इत्युक्तौ प्रयोगः अस्ति चेत् तत्र अत्यन्त कन् प्रत्ययः अन्यस्मिन्नपि अर्थे इष्यते परन्तु साक्षात् तदेव मया उक्तं। प्रयोगः इष्यते, कन् प्रत्ययः अत्यन्तस्वार्थिकः साक्षात् सूत्रकारेण नोक्तः परन्तु तादृशप्रयोगाः उपलभ्यन्ते इति कृत्वा तत् साधनीयं। साधनार्थं किं कर्तव्यं? योगविभागादिकं क्रियते। सा वचने वचनमात्रे भवति इत्यभिप्रायेण तत्र योजयित्वा न सामि वचने इत्यत्र ज्ञापयिष्यमाणः। अत्र न ज्ञाप्यते, अग्रे वक्ष्यते। प्रकृते प्रश्नः कः तदनुसारेण पश्यतु। प्रश्नः कः अत्र किं ज्ञाप्यते? आर्यशब्दात् कप्रत्ययः भवति इति भवता उच्यते अन्तरङ्गः। आर्यशब्दात् कप्रत्ययविधायकं शास्त्रं ब्रूहि इति मया पृष्टं। शास्त्रं नास्ति चेत् आर्यका इति रूपद्वयं कथम्? आर्यशब्दात् कप्रत्ययविधायकम् अनुशासनं किञ्चित् स्यात् तदा आर्यशब्दात् कप्रत्ययः पूर्वं स्यात् अनन्तरं तद्धित स्त्रीप्रत्ययः स्यात् इति वक्तुं शक्यते। आर्यशब्दात् कप्रत्ययविधायकम् अनुशासनमेव नास्ति खलु इति पृष्टे तत्र किं समाधानम् उक्तं? तादृशीं चिन्ताम् अकुर्वन्तु। अग्रे अहं व्यवस्थां करिष्यामि। किं नसामि वचने इत्यत्र इतरेभ्यः अपि शब्देभ्यः कन् प्रत्यय येभ्यः पाणिनिना याभ्यः प्रकृतिभ्यः पाणिनिना कन् प्रत्ययः उक्तः ततः अन्येभ्योऽपि शब्देभ्यः कन् प्रत्ययः इष्यते इति अग्रे व्यवस्थापयिष्यते। तेन अग्रे व्यवस्थापयिष्यमाण प्रकारेण आर्यशब्दादपि कन् प्रत्ययः सिद्ध्यति। कन् प्रत्यये सिद्धे तेनैव अत्र कप्रत्ययस्य प्रसङ्गः सञ्चारणीयः। अतः कप्रत्ययस्य प्रसङ्गः आर्यशब्दादपि अस्ति इत्यर्थः। इदानीं किम्? अत्र लिखितम् आग्रहण सामर्थ्यात्। तत्र कुत्र आग्रहणम्? आग्रहण भवता पङ्क्तिः अर्थः सम्यक् न गृहीतः। भवता तु पूर्वं पृष्टं सामिवचने इति ज्ञापयिष्यमाणः इति। इदानीं त्यक्त्वा अग्रे पृच्छति आग्रहणसामर्थ्यात् इति। आग्रहणसामर्थ्यात् कोऽर्थः? इदानीं ङीग्रहणसामर्थ्यात् लोहिनिका इत्यत्र लोहितशब्दात् कः प्रत्ययद्वयं प्रसक्तं। कः? लोहितान् मणौ। तत्र तु वार्तिकम् उक्तं। पश्यन्तु केन सूत्रेण कार्य ज्ञाप्रातिपदिकाः लोहितशब्दः खलु वर्णादनुदात्तात्तोपधात्तो नः इति ज्ञीप्नत्वे स्याताम्। तेनैव लोहितान् मणौ इति कत्वञ्च स्यात्।
अन्यतरेण भाव्यम्। प्रथमं कप्रत्ययो भवति वा आहोस्वित् वर्णादनुदात्तात्तोपधात्तो नः इति ज्ञीप्नत्वे स्यातां वा इति पृष्टम्। तत्र ज्ञीप्नत्वापेक्षया लोहितान्मणौ इति वाक्यविहिता, लोहितान्मणौ इति सूत्रमेव खलु, लोहितान्मणौ इति सूत्रविहिता कप्रत्ययः परः अन्तरङ्गश्च इति कृत्वा तदेव पूर्वं स्यात्। पूर्वं जाते लोहितका इत्येव रूपं, लोहितिका इत्येव रूपं स्यात्, लोहिनिका इति रूपं न स्यात् इति खलु आपत्तिः कृता। इदानीम् अस्मिन् सूत्रे ज्ञीप् ग्रहणेन किं कृतम्? अस्मिन् सूत्रे ज्ञीप् ग्रहणेन किं कृतम्? अंतरंगम परम अंतरंगमपि कप्रत्ययं कन् प्रत्ययं बाधित्वा लोहितान्मणो इति परम कन् प्रत्ययः परः एवं अंतरंगश्च अंतरंगमपि कन् प्रत्ययं बाधित्वा अस्मिन् सूत्रे ज्ञीप् ग्रहणात् किं भवति? प्रथमं ज्ञीप् प्रत्ययो भवति। नाम वर्णादनुदात्तात्तोपधात्तो नः इति ज्ञीप् भवति, तदनन्तरं कप् प्रत्ययो भवति इति व्यवस्थापितं। तद्वत् आर्यशब्देपि वक्तव्यम्। आर्यशब्दादपि द्वयोः प्रसङ्गः वक्तव्यः। आर्यशब्दात् कप् प्रत्ययः, आर्यशब्दात् स्त्री प्रत्ययः इति। आर्यशब्दात् कप् प्रत्ययः केन सूत्रेण प्रवर्तते इति प्रष्टव्यं। सूत्रं तु नास्ति, तत्र तु लोहितान्मणो इति कन् प्रत्ययविधायकं शास्त्रमासीत् लोहितशब्दात्। आर्यशब्दात् कन् प्रत्ययविधायकं शास्त्रं किमस्ति? नास्ति। तर्हि तद् उदाहरणं कथं भवति इति पृष्टे समाधानं किम् उक्तं? नसामि वचने इत्यत्र योगविभागेन इतराभ्यः अपि प्रकृतिभ्यः कन् प्रत्ययो भवति इति व्यवस्थाप्यते। तेन प्राप्तः कन् प्रत्ययः अत्र स्वीकर्तव्यः। अतः कन् प्रत्ययो अपि प्राप्तः, स्त्री प्रत्ययो अपि प्राप्तः, अत्र टाप् प्रत्ययो अपि प्राप्तः। प्रथमं किं कर्तव्यम्? अन्तरङ्गत्वात् कन् प्रत्यये कर्तव्ये अस्मिन् सूत्रे आग्रहणसामर्थ्यात् अंतरंगमपि कनं बाधित्वा प्रथमम् आवेव कर्तव्यः। आग्रहणसामर्थ्यादित्यस्य अस्मिन् सूत्रे ज्ञाप् इत्यत्र आग्रहणसामर्थ्यात् अत्र अंतरंगम् अत्र दीक्षितः किं करोति इति ज्ञायते खलु। यत्र कन् प्रत्ययस्य प्रसंगो नास्ति, कन् प्रत्ययस्य प्रसंगं कल्पयति, तत्र च अंतरंगत्वं च कल्पयति, तस्य बाधनं करोति। अतः अग्रे व्याख्यातुः कार्यं ददाति। अत्र एवं व्याख्यानेनैव अवगतं वा? अस्माकं किं ज्ञायते? अर्थं मनोरमा पठनकालेनैव अग्रे शब्दार्थकारः किं वक्ष्यति, कुत्र विरोधं करोति इति स्पष्टम् अवगम्यते। यत्र अस्माकं पठनकाले एव किञ्चित् जिम्मिक् दृश्यते, तर्हि अग्रे अवश्यं शब्दरत्नकारः किञ्चित् वक्ष्यति इति अवश्यं ज्ञातुं शक्यते। अत्र बहु कलहं करोति, रूपद्वयं नाङ्गीकरोति। नसामि वचने इति भवती पृष्टं खलु, तत् कथम् इति। अहम् इदानीं मया किमर्थं नोक्तं? इदानीम् उच्यते चेत् अग्रे शब्दरत्नस्य प्रतिपादनावसरे तत् स्वारस्यं गच्छति। तत्र किं वक्तव्यम् इति उभाभ्यां कस्मिन् तत्र नसामि वचने इत्यनेन उभाभ्यां कीदृशः अर्थः स्वीकृतः इति विचारणीयम्। उभाभ्यां भिन्नः अर्थः स्वीकृतः, अतः कलहः आगतः। इदानीम् अस्माकम् एतावदेव अपेक्षते। तत्र कन् प्रत्ययस्यापि प्रसङ्गः अस्ति, स्त्री प्रत्ययस्यापि प्रसङ्गः अस्ति। ततः पूर्वमपि प्रश्नः अस्ति, कन् प्रत्ययः केन सूत्रेण इति पृष्टे सूत्रं नास्ति चेदपि ज्ञाप्यते, तावता आग्रहणसामर्थ्यम् आयाति। अवगतं वा? इदानीं स्यादेतत् एवं सति बहुगोमत्का इति न सिद्ध्येत् कपः प्राक् उगिल्लक्षणज्ञे प्रसंगादिति चेन्मैवं। पंक्तिं पठित्वा कस्यचित् बोधो जातः वा? भट्ट जी बताइए, किं गृहीतम्? स्यादेतत् एवं सति इति कथनेन एवं सति इति कुत्र प्रयुज्यते? बालिकेपि वक्तुं बालिकाः अपि वक्तुं प्रभवन्ति। इदानीं किम् उक्तं? कौमुद्यां का व्यवस्था कृता? तद्धितप्रत्ययः पूर्वं वा ज्ञीप् ग्रहणं ज्ञाप् प्रवृत्तिः पूर्वा वा इति। अतएव रूपद्वयं लोहिनिका लोहितिका, आर्यिका आर्यका इति रूपद्वयम् इत्युक्तं। स्मरन्तु, मम
बहुगोमत्का इत्येव इष्यते। भवत् एवं सति नाम भवदुक्तनियमानुसारेण ज्ञाप्यन्तात् तद्धितोत्पत्तिः यथा स्यात् ज्ञाभ्यां प्राङ् मा भूत् तद्धितोत्पत्तिः ज्ञाभ्यां प्राङ् मा भूत् इति भवतां नियमः। तन्नियमः सः नियमः भवतामेव कण्ठं प्रतिबध्नाति। कुतः? तत्र लक्ष्यं तु बहुगोमत्का इत्येव। परन्तु बहुगोमतीका इति प्राप्नोति। अतः बहुगोमत् शब्दः मधुबन्तः इति कृत्वा उगित् उगितश्च इति सूत्रेण ज्ञि प्रत्ययः प्राप्नोति। सामासिकः इदानीं बहुगोमत्कः इति बहुव्रीहिसमासः इति कृत्वा कप् प्रत्ययश्च प्राप्नोति। उगितश्च इति ज्ञि प्रत्ययः, द्वितीयं बहुशेषे विभाषा इति कप् प्रत्ययः समासः खलु। अन्यथा नद्युतश्च इति कप् प्रत्ययो वा भवति? नद्युतश्च भवति वा? भवति, नद्यन्तमेव खलु। बहुगोमती समास इति बहुव्रीहिः खलु। बहुव्रीहौ कप् प्रत्ययः स्वारसिकः, बहुव्रीहौ कप् प्रत्ययः प्राप्नोति। कप् प्रत्यय उभयोर्मध्ये कतरत् कर्तव्यम् इत्युक्तौ भवदुक्तनियमानुसारेण सामासिकः यः कप् प्रत्ययः सोऽपि अत्यन्तस्वार्थिकः, समासान्तः यः कप् प्रत्ययः तस्य कोऽपि अर्थो नास्ति, तेन अर्थविशेषोऽपि न द्योत्यते इति कृत्वा अत्र अत्यन्तस्वार्थिकः कप् प्रत्ययः प्राप्तः, उगितश्च इति ज्ञीप् च प्राप्तः। भवदुक्तनियमानुसारेण पूर्वं किं कर्तव्यं? ज्ञे प्रत्ययः। तर्हि बहुगोमती इति जाते एव भवता कप् प्रत्ययः कर्तव्यः। बहुगोमतीका इत्येव स्यात्। बहुगोमत्कः मम दृश्यते बहुगोमत्का इति बहुगोमत्का इत्येव इष्यते, तन्न सिद्ध्येत् इति चेत् एवं सति बहुगोमत्का इति न सिद्ध्येत्। कुतः? कपः प्राग् उगिल्लक्षणज्ञीप् प्रसङ्गात्। उक्तनियमानुसारेण उगिल्लक्षणज्ञीप् पूर्वं कर्तव्यं वा कप् प्रत्ययः पूर्वं कर्तव्यं वा इत्युक्तौ कपः अन्तरङ्गत्वेपि अंतरंगमपि कपं बाधित्वा उक्तज्ञापकात् सूत्रे ज्ञापग्रहणसामर्थ्यात् प्रथमं ज्ञीपेव पूर्वं कर्तव्यं। ज्ञीपि कृतायां बहुगोमतीका इत्येव रूपं स्यात् बहुगोमत्का। भवद्भिः एकः प्रश्नः प्रष्टव्यः। बहुगोमतीका इति साधुर्भवतु, बहुगोमत्का इत्येव साधुः इति किमर्थं? लक्षणैकचक्षुष्काः सूत्रम् उक्तज्ञापकेन तत्तु अस्माकं नास्ति। भाष्यकारैः बहुगोमत्का इत्यस्मिन् पक्षे आग्रहः प्रदर्शितः। अयमेव शब्दः साधुः इति। तत्र न बहुव्रीहो इत्युच्यते खलु। न बहुव्रीहो इति मूले किमस्ति? त्वत्कपितृकः मत्कपितृकः इत्यत्र रूपे इष्टापत्तिं कृत्वा एतत् सूत्रं प्रत्याख्यातमाकरे इति। तत्र त्वकत्पितृकः इति इष्टं वा त्वत्कपितृकः इत्यत्र इष्टं वा इत्युक्तौ सूत्रं तु उभयं बोधयति। निर्णयः अस्माभिः कर्तुं न शक्यते। यथा भाष्यकारः वदति तथा स्वीकर्तव्यम्। अत्रापि बहुगोमत्का इत्येव साधुः इति तेन उक्तं, स्वीकर्तव्यं। कुत्रचित् शास्त्रं तु व्याकरणसादि एव खलु। कुत्रचित् तस्य अन्तिमप्रमाणं तु स्वीकर्तव्यम्। अन्त्यं प्रमाणम् अतः पाणिनिः पतञ्जलिः इति अन्त्यं प्रमाणमिति स्वीक्रियते। अन्त्यं प्रमाणे अन्त्ये प्रमाणे एवं केवलं व्याकरणे एव न, मैथमेटिक्स् मध्ये वा लौकिकविद्यास्वपि पश्यन्तु, एकस्मिन् स्तरे ते ततः परं नियमान् नालोचयन्ति। तत्र तत उपरि नियमः न गच्छति, तदुपरि नियमः गच्छति चेत् अनवस्थैव भविष्यति। क्वचित् तद् स्थगनीयमेव। अतः पतञ्जलिः इति एकम् अस्माकम् अवधि, तस्य उपरि शङ्का न क्रियते। तत्र एवं क्रियते चेत् अस्मिन् जन्मनि व्याकरणशास्त्रं न समाप्तं। अन्यः एकः साधु इति वदति चेत् अपरः अन्यदागत्य इदं सम्यक् नास्ति इत्येव वदति। अतः अल्टिमेट् एकः स्थापनीयः। इदं केवलं व्याकरणे न, सर्वस्मिन्नपि शास्त्रे अयं पन्थाः वर्तते। आधुनिकविद्यास्वपि इति भवतु। एवं सति बहुगोमत्का इति न सिद्ध्येत्। कपः प्राक् उगिल्लक्षणज्ञेप्रसङ्गात् इति चेत् नैवम् इतः परं किञ्चित् विचित्रं वदति। पुनः शब्दरत्नकार्यस्य कार्यं वक्तुम् अहम् अत्र वदामि। अहं तेनाली कृते छात्रान् पाठयामि खलु, तान् कृते वदामि 20 अङ्कानां कृते प्रश्नाः अपेक्षन्ते। अधिकाः प्रश्नाः अधिकानाम् अङ्कानां कृते किं कर्तव्यम्? अधिकः विचारः अपेक्षते। छात्राणां 20 अङ्कानां कृते प्रश्नपत्रम् अपेक्षते चेत् एतादृशाः विचाराः मध्ये मध्ये योजनीयाः। अन्यथा 5 अङ्कानां एतावत्पर्यन्तं यः विचारः आगतः तस्य कृते कति अङ्काः? या 5 एव अङ्काः, 10 अङ्काः। 20 अङ्कानां कृते विचारः अपेक्षते खलु, अग्रिमः विचारः। मध्ये विरोधः कश्चन तादृशं स्टेट्मेण्ट् दातव्यं
स्टेट्मेंट दातेन किं वदति इति विरोधाभासं विरोधः न विरोधाभासः स्टेट्मेंट तथैव खलु अद्यत्वे तद् मोडर् स्टैल् अपि अस्ति तादृशं स्टेट्मेंट एकं दातव्यं तेन सर्वेषां विरोधभानं स्यात् तथा न अस्य अभिप्रायः अयं न इति खलु तादृशम् एकं स्टेट्मेंट अत्र मनोरमाकारः ददाति पश्यन्तु अकृते एव समासे अलौकिके प्रक्रियावाक्ये एव उत्तरपदस्य तत्र एकैकं पदं सर्वं अग्रे शब्दरत्नकारस्य खण्डनार्थम् अवकाशं ददाति अकृते एव समासे अलौकिक प्रक्रियावाक्ये एव उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति वक्ष्यमाणत्वात् स च विभक्तेः पुरस्तादित्येके परस्तादिति पक्षे तु तद्धितान्तत्वाद् सुब्लुकि पुनः सुबि च अकृते समास इति सिद्धान्तः। इदं समाधान प्रश्नः कः आसीत् बहुगोमत्का इति रूपमिष्यते भवदीय नियमानुसारेण बहुगोमतीका इति प्राप्नोति तत् कथं वारणीयम् इत्युक्तौ एकं कार्यं करोमि बहुगोमतीका खलु बहु सु गोमती सु अथवा बहुजस् गोमती जस् इति किमपि स्वीकुर्वन्तु एकवचने बहुजस् एकवचनमेव स्वीकुर्मः बहु सु गोमती सु इदम् अलौकिकं विग्रहवाक्यम् इदानीम् अस्यामेव अवस्थायां समासः न कृतः इदानीं समासोऽपि प्राप्तः समासान्त कप्रत्ययोऽपि प्राप्तः अकृते एव समासे अलौकिके प्रक्रियावाक्ये एव उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति वक्ष्यमाणत्वात् किं वदति किं लक्ष्यं बहु सु गोमती सु अथवा बहुजस् गोमती जस् तत्र उत्तरपदं किं गोमती गोमत् शब्दः उत्तरपदं वा गोमती शब्दः उत्तरपदं वा हेलो गोमती शब्दः उत्तरपदं वा गोमत् शब्दः उत्तरपदं वा गोमती तत्र खलु तत्र पूर्वमेव गोमती शब्द गोमत् शब्दात् गीपं कृत्वा यदा समासः क्रियते समासात् प्रागे अलौकिके विग्रहवाक्ये उत्तरपदस्य अवयवीभूय इदं नाम बहु जस् गोमती जस् इत्यत्र गोमती शब्दस्य अवयवीभूय अयं कप्रत्ययः भवति कप्रत्यये सति बहुगोमती का इति प्राप्नोति इति भवताम् आशयः परन्तु किं रूपम् इष्यते वस्तुतः बहुगोमत्का इति इष्यते इदानीं गीप् पूर्वं वारणीयमस्ति गीप् वारणोपायं वदति बहु जस् गोमत् जस् इत्येव स्वीकुर्वन्तु उभयोः गोमती इति शब्दः अयमेव उक्तं खलु मया विरोधम् अग्रे शब्दरत्नकारस्य कार्यं दातुमेव बहु जस् गोमत् जस् इति कथं भवति इत्येव सः पृच्छति परन्तु सिद्धवत्कृत्य बहु जस् गोमत् जस् इति वर्तते इदानीम् उगितश्च इति ज्ञप्रत्ययोऽपि प्राप्तः किं समासान्तः कप्रत्ययोऽपि कप्रत्ययः अपि प्राप्तः इदानीम् अत्र उगित् किमस्ति गोमत् शब्दः तस्यैव उत्तरपदं च किं वर्तते गोमत् शब्द गोमती नास्ति खलु गोमत् शब्द एव खलु इदानीं बहु जस् गोमत् जस् इत्यत्र मया गीप्रत्ययः न कृतः खलु अतः उत्तरपदं किं गोमत् अतः उत्तरपदस्य अयम् अवयवीभूय कः समासान्तः यः प्रत्ययः उत्तरपदस्य अवयवीभूय कप्रत्ययः प्रवर्तते उत्तरपदस्य अवयवीभूव प्रवर्तते चेत् बहु गोमत् का इति जातम् इदानीम् उगित्वप्रयुक्तं कार्यं तु नैव प्राप्तम् कुतः मध्ये ककारेण व्यवधानम् आगतम् यद्यपि गोमत् इति उगिदन्तमस्ति उगिदन्तत्वेपि कस्य गोमत् इति उगिदन्तमेव खलु मतु प्रत्ययान्तः खलु बहु गोमत्
इदानीम् अत्र सावधानं पश्यन्तु। इदानीं मया इदं वारं वारं किमर्थम् उच्यते, अग्रे खण्डनावसरे अयम् अंशः सम्यक् स्फुरति चेत् खण्डने विषये अन्यथा पुनः मनोरमा पठनीया वदति। बहु जस् गोमत् जस् इति वर्तते। अस्याम् अवस्थायां ङि प्रत्ययोऽपि प्राप्तः, कप् प्रत्ययोऽपि प्राप्तः। कप् प्रत्ययः जायमानः अयं कप् प्रत्ययः अकृत्, परन्तु समासः न कृतः। समासः मया न क्रियते। अकृते एव समासे अलौकिक प्रक्रिया वाक्ये एव उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते चेत् किं जातं? बहुगोमत् का इति जातम्। इदानीं बहुगोमत् का इति अयं यः इदानीं स्त्रीप्रत्ययस्य प्रसङ्गो नास्ति इति तेन वक्तव्यं। कुतः? स च विभक्तेः पुरस्तादित्येके परस्तात् विभक्ते नाम बहु जस् गोमत् जस् इति वर्तते। इदानीं जस् इत्यस्मात् पूर्वम् अयं कप् प्रत्ययो भवति वा, जस् इत्यस्य परं भवति वा इति पुनः विकल्पः कृतः। कथं शब्दराशि वर्तते? बहु जस् गोमत् जस्। गोमत् जस् इत्यस्य पूर्वं वा जस् इत्यस्य अनन्तरं वा? कुतः? समासस्तु न कृतः। समासे कृते जसः लुक् स्यात् सुपोधातुप्रातिपदिकयोः। अकृते एव समासे अलौकिक प्रक्रिया वाक्य अवस्थायामेव समासान्तः प्रत्ययः प्रवर्तते। एतावत्पर्यन्तं समीचीनं। परन्तु अत्र विरोधः कुत्र? अकृते एव समासे इति वदति। किमर्थं समासः न क्रियते इति एकं वक्तव्यं। द्वितीयम्, उत्तरपदस्य अवयवीभूय अयं समासान्तः इति तस्य नाम। समासो नाम कः? विशिष्टः। सम्पूर्णं मिलित्वा खलु समासः। अतएव तस्य अन्तः ग्रन्थकारः किं वदति? अयं यद्यपि समासान्तः, परन्तु कस्य अवयवः? उत्तरपदस्य अवयवः इति विरुद्धं स्टेट्मेण्ट्। अग्रे तस्य अभिप्रायविशेषः अस्ति। अयं केवलं किञ्चित् कालं तिष्ठति। किमर्थं समासं विना न तिष्ठति? किञ्चित् कालं समासं विना तिष्ठति। समासं विना किञ्चित् कालं तथैव तिष्ठति। प्रथमं कप् प्रत्ययो भवति। समासात् प्राक् पूर्वं कप् प्रत्ययो भवति। कप् प्रत्ययः सोऽपि विभक्तेः पूर्वं भवति इति केषाञ्चित् पक्षः, विभक्त्यनन्तरं भवति इति केषाञ्चित् पक्षः। इदानीं विभक्तेः पूर्वं भवति इति स्वीकुर्मः। विभक्ति नाम द्वितीया विभक्तिः या श्रूयते, नाम बहु जस् गोमत् जस् इति या विभक्तिः श्रूयते, ततः जसः प्राक् उत्तरपदस्य अवयवीभूय अयं समासान्तः प्रत्ययः प्रवर्तते। इदानीम् उत्तरपदस्य अवयवो जातः। इदानीम् उत्तरपदं किं जातं? गोमत्का। गोमत्का इति उगिदन्तं नास्ति इति कृत्वा उगितश्च इति ङि प्रत्ययः कदा कर्तव्यः? बहुगोमत् शब्दे निष्पन्ने समासादिकार्येऽपि कृते तदा खलु विशिष्टात् खलु ङि प्रत्ययः कर्तव्यः। यद्यपि उगिदन्तं तु गोमती शब्द एव। अत्र अनुपसर्जन स्त्री प्रत्यय विषये तदादि नियमो न प्रवर्तते। इदम् अवगतं खलु? बहुगोमती इत्यत्र यः परिभाषायाः विषयः कृतः, परन्तु सिद्धान्तिना यः अर्थः अभिमतः तस्मात् विलक्षण एव अर्थः स्वीकृतः। मया उक्तं स्त्री साधारण विषये स्त्री प्रत्यय चानुपसर्जनेन इति नियमः अनुपसर्जन स्त्री प्रत्यय नियमो न प्रवर्तते। अतः बहु उगितश्च इत्यत्र वस्तुतः स्त्री प्रत्यय चानुपसर्जनेन इति निषेधो न प्रवर्तते, प्रत्ययग्रहणपरिभाषैव प्रवर्तते। तत्र उगित्वम् अस्ति खलु, तत्र प्रत्ययग्रहणपरिभाषापि न प्रवर्तते। कुतः? प्रत्ययग्रहणपरिभाषापि यत्र प्रत्ययसाधारणे प्रत्ययग्रहणपरिभाषा न प्रवर्तते। उगित्वं प्रत्ययेपि अस्ति, उगित्वम् आदेशेपि अस्ति। आदेशेपि अस्ति, इतरत्रापि अस्ति कृत्वा उगित्वं यदस्ति उगित्वं प्रत्ययसाधारणम्। अतः उगित्वविषये भवता किं न प्रत्ययग्रहणपरिभाषापि न प्रवर्तते। अतः उगित् इत्युक्तौ उगित् प्रत्ययः यस्मात् विहितस्तादिशतु तदन्तशब्दस्वरूपम् इत्यर्थः नायाति। बहुगोमती इत्येव उगिदन्तं भवितुमर्हति इति कृत्वा उगितश्च इति ङि प्रत्ययः कदा भवति? यदा समासप्रयुक्तं कार्यं जातं तदा एव ङि प्रत्ययः कर्तव्यः। विशिष्टात् खलु। इदानीं कुतः बहुगोमती शब्दः
गोमती शब्देन गोमती शब्दं निष्पाद्य अयमेकः विशेषः। यदि मया प्रथमं गोमती शब्दः गोमती गावः अस्यां सन्ति अस्याः सन्ति इति गोमती शब्दः, तादृशं शब्दं स्वीकृत्य बह्व्यः गोमत्यः इति शब्दे तु बहुगोमतीकः इति रूपम् इष्टमेव। कस्मिन् अर्थे बहुगोमतीकः इत्यापत्तिं करोति? बहवः गोमन्तः गोमन्तः यस्मिन् इत्यर्थेपि बहुगोमतीकः इति प्राप्नोति इत्येव दूषणस्य अभिप्रायः। सः एकः विषयः स्मर्तव्यः। बहुगोमतीकः इति रूपं सर्वदा निश्चितेन। यदा मया गोमती शब्देनैव प्रथमं गोमती शब्दः निष्पादितः, अनन्तरं तस्य बहुशब्देन समासः कृतः, सः बहुगोमती शब्दः एव। परन्तु तत्र ग्यन्तं पूर्वं वा तद्धितप्रत्ययः पूर्वं वा इति शङ्कैव नास्ति। कुतः? शब्दः एव तादृशः वर्तते। इयं शङ्का कुत्र? यत्र गोमच्छब्दात् वर्तिपदार्थः पुंलिङ्गः अन्यपदार्थश्च स्त्रीलिङ्गः, तादृशस्थलविशेषे अन्यपदार्थप्रयुक्तस्त्रीत्ववशात् उगितश्च इति ज्ञि प्राप्नोति, सामासिकप्रयुक्त कप्रत्ययश्च प्राप्नोति। तादृशस्थले एव बहुगोमत्का इति इष्यते इति ग्रन्थकर्ताशयः। भेदः गृहीतः खलु। अतः स्त्रीत्वं किं गतम्? अन्यपदार्थगतम्। अतः अन्यपदार्थः कदा समासे कृते एव भवताम् उगितश्च इति ज्ञेपः प्रसक्तिः। भवता तु एवं न चिन्तनीयं। गोमती शब्दः पूर्वमेव निष्पाद्यताम्। गोमती शब्दे निष्पन्ने बहु गोमती इति वर्तते ज्ञप्रत्ययः, तत्र चेत् बहुगोमतीकः इत्येव रूपमिष्यते। तत्र विरोधः न कृतः। तत्र उभयोः प्रसङ्गोऽपि नास्ति खलु। कुत्र विरोधः? गोमच्छब्दः पुंलिङ्गः, परन्तु बहुगोमती शब्दः अन्यपदार्थः यदा स्त्रीलिङ्गो भवति तदा बहुगोमत्कः इति रूपमिष्यते, तदापि बहुगोमतीकः इति प्राप्नोति। इदमेव ग्रन्थकर्तुः स्वारस्यं वर्तते। सामान्यतः बहुगोमत्कः इति सर्वत्र बहुगोमत्कः इति न वदति। गृहीतं वा? किं गृहीतम्? भवता न गृहीतमिति मया गृहीतम्। मया किम् उक्तमिति भवान् वदतु। यदा च भवता गृहीतं न गृहीतमिति मया गृहीतं, भवता गृहीतमिति तु भवता न गृहीतं। पुनः वदामि। किं लक्ष्यं वदति? बहुगोमत्कः इति इष्यते, बहुगोमतीकः इति प्राप्नोति इति वदति। कोऽभिप्रायः? मया उक्तं बहुगोमतीकः इति सुतरां नेष्यते वा चेत् तथा न। यदा गोमती शब्दः पूर्वमेव निष्पद्यते, बहुशब्देन समासः न कृतः। गोमती स्त्रीलिङ्ग गोमान् शब्दः यथा पुंलिङ्गे भवति, गोमती शब्दः स्त्रीलिङ्गे भवति वा न वा? अवश्यं भवति। गोमती शब्देन समासः क्रियते चेत् अत्र प्रकृतसूत्रस्य विषये प्रकृतविचारस्य विषये एव नास्ति। कुतः? तत्र ज्ञीवेव पूर्वं भवति। अतः ज्ञन्तेनेव खलु समासः कृतः। परन्तु तादृशं लक्ष्यं न स्वीकर्तव्यं। गोमच्छब्दार्थः पुंलिङ्गे, बहुव्रीह्यर्थश्च स्त्रीलिङ्गे यदा भवति, बहवः गोमन्तः यस्यां शालायाम् इति स्वीकुर्वन्तु। इदानीम् अन्यपदार्थः कः? शाला स्त्री। अतः स्त्रीत्वप्रयुक्तं कार्यं कदा आगच्छति? कृते समासे अन्यपदार्थः कदा भाति? समासे कृते खलु। समासात् प्राक् अन्यपदार्थो नास्ति। कृते समासे अन्यपदार्थवशात् स्त्रीत्वं तद्वशात् उगितश्च इति ज्ञेयम्। अयं किं वदति दीक्षितः? बहुगोमत्का इत्यत्र अकृते एव समासे अलौकिके प्रक्रियावाक्ये उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति कृत्वा बहुगोमत्का इति पूर्वं जातं। बहुगोमत्का इदानीम् उगितश्च इति कृते समासे अकृते समासे अकृते समासे अलौकिके प्रक्रियावाक्ये भवतां समासान्तः प्रत्ययश्चेत् ङी प्रत्ययः कदा भवति? कृते समासे अन्यपदार्थे च ज्ञाते अन्यपदार्थः यदा स्त्री भवति तदा खलु ङीपः प्रसक्तिः। अत्र समासः कृतः, कृते समासे अन्यपदार्थः स्त्री अस्ति, तद्वशात् उगितश्च इति ङीप् कर्तव्यं। परन्तु उगितत्वं नास्ति। इदानीं कप्रति अलौकिके प्रक्रियावाक्ये मध्ये आगतः खलु। अतः तस्य उगित् अस्ति चेदपि उगिदन्तं नास्ति, अन्ते उगित् नास्ति इति कृत्वा उत्तरपदस्य अवयवीभूय प्रवर्तते इति कृत्वा अयम् उगिदन्तो न जातः इति कृत्वा बहुगोमत्का इत्यत्र ङीप् न भवति इति समाधानम् उक्तं। गृहीतं वा? किं गृहीतम्? इदानीं
इदानीं तत्र लौकिकप्रक्रियावाक्ये पूर्वं किं कृतं तत्र कप् कृतः तेन तेन बहु गोमत्का आशंका का आसीत् आशंका एवमस्ति यत् पूर्वं पूर्वं यदा समासः भवति तर्हि बहवः गोमत्काः भो गोमत्का इति न सिद्ध्यति भवद्भिः एकः नियमः उक्तः कः नियमः कौमुद्याम् उक्तं नियमं वदतु भोः तद्धितोत्पत्तिर्यथा स्यात् ज्ञाभ्यां प्राङ् मा भूत् ज्ञन्तात् तद्धितोत्पत्तिः यथा स्यात् ज्ञाभ्यां प्राङ् मा भूत् भवदुक्तनियमानुसारेणैव अत्र बहुगोमतीका इत्येव रूपं स्यात् बहुगोमत्का इति न स्यात् इष्यते च बहुगोमत्का इत्युक्तं तदा मया उक्तं बहुगोमतीका इति सर्वदा नेष्यते इति न यदा गोमती शब्देन समासः क्रियते तदा बहुगोमतीका इत्येव शब्दः परन्तु स्थलं कीदृशं वदति उक्तपूर्वोक्त लक्ष्यानुसारेण खलु वक्तव्यं द्वयोः कार्योः युगपत् प्रवृत्तिः यत्र तादृशं स्थलमानेयं गोमती शब्देन तु समासः क्रियते चेत् ङीप् कप् प्रत्ययोः युगपत् प्राप्तिर्नास्ति पूर्वमेव ङीप् प्रत्ययो जातः अनन्तरं कप् प्रत्ययः आगच्छति इति कृत्वा पूर्व आर्यका आर्यिका इति वन्दितं न भवति इति कृत्वा कीदृशं स्थलं स्वीकर्तव्यं गोमच्छब्देन पुंलिङ्गेन गोमच्छब्देन समासः यदा कृतः अन्यपदार्थश्च स्त्रीलिङ्गः यदा भवति तदा किं भवति बहुगोमच्छब्दः इदानीम् अन्यपदार्थं स्वीकृत्य ङी उगितश्च अन्यपदार्थं स्त्रीत्वं स्वीकृत्य उगित्वप्रयुक्त ङी समासं स्वीकृत्य कप् प्रत्ययः उभयं प्राप्तं कतरत् कर्तव्यम् इत्युक्तौ नियमानुसारेण ङीपेव पूर्वं कर्तव्यम् इत्यागतम् इति पृष्टे एकं तथा नास्ति अहं समास उगितश्च इति ङी प्रत्ययः अन्यपदार्थगतं स्त्रीत्वमालोच्यैव कृते समासे अन्यपदार्थे च अवगते तद्गतं स्त्रीत्वं स्वीकृत्यैव विशिष्टाद् ङी प्रत्ययो भवति मया तु अत्र किं क्रियते अकृते एव समासे उत्तरपदस्य अवयवीभूय समासान्तः पूर्वमेव क्रियते इति कृत्वा समासात् प्रागेव कप् प्रत्यये कृते इदानीम् अस्य उगितं तत्त्वमेव भग्नम् इति कृत्वा अवश्यं बहुगोमत्का इति भवति इत्युक्तं मध्ये ग्रन्थे विद्यमानं मया एकं योजितं किं तद् बहुगोमतीका इति सुतरां नास्ति इति न अस्मिन् अर्थे नास्ति एवमेव योजनीयं कुतः यदा आपाद्यते द्वयोः समकालप्राप्तयोः समकाले प्राप्तिर्वक्तव्या गोमती शब्देन समासः क्रियते चेत् समकालप्राप्तिर्नास्ति पूर्वमेव ङी प्रत्ययः जातः अनन्तरं कप् प्रत्ययः प्राप्नोति इति वैलक्षण्यम् आयाति अकृते एव समासे अलौकिकप्रक्रियावाक्ये एव उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति वक्ष्यमाणत्वात् स च विभक्तेः पुरस्तादित्येके परस्तादिति पक्षे तु तद्धितान्तत्वात् सुब्लुकी पुनः सुपि च अकृते समासः इति सिद्धान्तः तदपि इदानीं राजन्नस्ति किं बहुजस् गोमत् जस् इति वर्तते अस्याम् अवस्थायामेव अस्माभिः कप् प्रत्ययः कृतः अत्र क्लेशो नास्ति बहुजस् गोमत् जस् इत्यत्र जसः प्रागेव कप् प्रत्ययः क्रियते चेत् बहु जस् गोमत्का जस् इदानीं विशिष्टस्य समासत्वमस्ति समासत्वात् प्रातिपदिकावयवस्य समासावयवस्य समासत्वेन प्रातिपदिकत्वेन सुबः लुक् इति अस्ति इदानीं विभक्तेः परः इदानीं जस् कप् प्रत्ययः विभक्तेः परो भवति इति चिन्तिताम् बहु जस् गोमत् जस् का इति वर्तते इदानीं तदा का अवस्था इत्युक्तौ परस्तादिति पक्षे तु इदानीं तद्धितान्तत्वात् सुब्लुक् पूर्वं तु समासत्वात् सुब्लुक् इदानीं तद्धितान्तत्वात् प्रातिपदिकत्वेन सुब्लुक् कप् प्रत्ययोपि तद्धितप्रत्ययः खलु तद्धितान्तत्वात् प्रातिपदिकत्वे सुब्लुकि पुनः सुपि च अकृते समासः तस्य तु तद्धितान्तं तु नेष्यते विचित्रं बोर्ड् अस्ति चेत् सम्यक् भवति इदमस्ति वा अस्ति
अनन्तरं गोमच्छब्दः अत्र जस् योजयति अत्रापि जस् इदानीं कप्रत्ययः कर्तव्यः कप्रत्ययः अत्र योजनीयो वा अत्र योजनीयो वा इति विचारं करोतु अत्र योज्यते चेत् इदानीम् अयं समासः अयं खलु समासः विशेषः कः अग्रे समासान्तः इति सूत्रे अविभावप्रकरणे एकः नियमः क्रियते बहु गोमत् कप् बहु गोमत् का खलु समासः एतत् समासान्तः इत्युच्यते नाम अयम् अन्तः नाम एतद् विशिष्टस्य समाससंज्ञा वा एतद् रहितस्य समाससंज्ञा वा इति विचारः क्रियते सिद्धान्तः कः एतद् रहितस्य एतन्मात्रस्यैव समाससंज्ञा अत एव समासान्तः द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकमभिसम्बध्यते इत्यत्र अन्तशब्दस्य को अर्थः समीपं तद्वत् समासान्तः इत्यत्रापि तथैव समासस्य समीपे श्रूयमाणः प्रत्ययः इत्यर्थः अयं सिद्धान्तः इदानीं तत्र विचारं कृत्वा तदेव मनोशब्दरत्नकारः अग्रे चिन्तयति इदानीं बहुजस् गोमत् जस् इत्यस्मात् प्रागेव कप् क्रियते चेत् अस्य समासत्वं समास अयं समासान्तो जातः इदानीं समासः इदानीं समासत्व वयं परन्तु अस्यैव अयं जस् प्रत्ययः अस्य सम्बन्धी एव खलु इति कृत्वा समासत्वात् प्रातिपदिकत्वात् सुब्लुक् यदि अस्मात् विशिष्टात् कप् प्रत्ययो भवति विशिष्टः अयं तद्धितान्तो जातः इदानीं खलु केवलं विशिष्टात् जसः अनन्तरं कप् प्रत्ययः भवति अस्य सम्पूर्णस्य तद्धितान्तत्वात् कप् प्रत्ययः कर्तव्यः तद्धितान्तत्वात् प्रातिपदिकसंज्ञा वक्तव्या प्रातिपदिकसंज्ञायां सुब्लुक् भवति सुब्लुकि सति पुनः समाससंज्ञा पुनः विशिष्टात् सुप्रत्ययः न क्रियते तद्धितादपि सुप्रत्ययः विशिष्टात् भवति परन्तु मया विशिष्टात् सुप्रत्ययः न क्रियते मध्ये किं क्रियते अनयोः यदा समासत्वं न सिद्धं खलु इदानीं बहु गोमत् कप् बहु जस् गोमत् जस् कप् इति वर्तते इदानीं तद्धितान्तो जातः तद्धितान्तत्वात् प्रातिपदिकत्वं कृतं प्रातिपदिकत्वे सुब्लुक् जातः अयं समासस्तु न जातः खलु समाससंज्ञा कर्तव्या किं क्रियते कप्लुक् तद्धितान्तत्वात् प्रातिपदिकसंज्ञां कृत्वा सुब्लुक् कृत्वा विशिष्टात् सुबम् अकृत्वा अनयोर्द्वयोः प्रथमं मया प्रातिपदिकसंज्ञा समाससंज्ञा क्रियते समाससंज्ञां कृत्वा प्रातिपदिकसंज्ञा पुनः क्रियते प्रातिपदिकसंज्ञां कृत्वा पुनः विभक्तिः क्रियते इति व्यवस्थां करोति परन्तु अत्र बहु अस्वारस्यं वर्तते कुतः बहु गौरवमस्ति खलु किं करोति कप् प्रत्ययं पूर्वं विशिष्टात् जसः अनन्तरं कप् प्रत्ययं करोति कप् प्रत्यय विशिष्टस्य प्रातिपदिकत्वं तद्धितान्तत्वात् प्रातिपदिकत्वं वदति तद्वशात् सुब्लुक् करोति विशिष्टात् तद्धितान्तस्य विशिष्ट इदानीम् अयं तद्धितः खलु बहु जस् गोमत् जस् बहु जस् गोमत् जस् कप् अस्मात् विभक्तिः कुतो नोत्पद्यते तन्न चिन्तयति नोत्पद्यते वाचा वदति नोत्पद्यते तस्य प्रातिपदिकसंज्ञा तु भवति प्रातिपदिकसंज्ञायां सुब्लुक् भवति सुब्लुक् भूत्वा मध्ये पुनः किञ्चित् कालानन्तरम् अहं बहु गोमच्छब्दयोः समासं करोमि समासं कृत्वा अनन्तरं पुनः प्रातिपदिकसंज्ञां करोमि प्रातिपदिकसंज्ञां कृत्वा इदानीं विभक्तिं करोमि इति द्वितीयपक्षं वदति तस्य तु कारणमस्ति कुतः इदम् अयं पक्षः एवमेव वक्तव्यः विभक्ति कुतः यः अयं समासान्तः कप् प्रत्ययः विभक्तेः पूर्वं भवति वा विभक्तेः परं भवति वा इत्यत्र निर्णायकहेतुर्नास्ति निर्णायकहेत्वभावे पूर्वमेव भवति इति मया कथं निश्चीयते सूत्रकारेण खलु प्रामाणिकसूत्रमुनित्रयेण केनचित् वक्तव्यं निर्णायकहेतुर्नास्ति इति कृत्वा मया किं क्रियते पूर्वं कप् प्रत्ययः क्रियते चेत् क्लेशेव नास्ति सौकर्यमस्ति अनन्तरं कप् प्रत्ययो न भवति इति वक्तुं न शक्यते इति कृत्वा सोऽपि पक्षः स्वीक्रियते इत्युक्तं शब्दरत्नकारस्तु तत्र व्यवस्थां करोति पूर्वमेव कर्तव्यमित्यत्र हेतुः उपलभ्यते इति शब्दरत्नकारः व्यवस्थापयति अत एव मया उक्तं खलु अत्र अयं यः ग्रन्थः परीक्षार्थं बहु उपयोगी ग्रन्थः विचारः सः किं करोति तस्य अनन्तरं शब्दरत्नकारः कथं खण्डयति इति अवगन्तुम् अयं समीचीनः ग्रन्थः परस्तादिति पक्षे तु तद्धितान्तत्वात् सुब्लुकि
पुनः सुपि च अकृते परन्तु किमर्थं न क्रियते इति न प्रष्टव्यम् अस्माकं तु लक्ष्यसिद्धिरपेक्षते इत्यभिप्रायेण किं परस्तादिति पक्षे तु तद्धितान्तत्वात् विशिष्टं कप्रत्यान्त एकं भवति केनापि न पृच्छ्यते विशिष्टं तद्धितान्तं कथं भवति इति कोऽपि न पृच्छति कप्रत्ययः यस्मात् विहितस्तदा दिदन्तं खलु कप्रत्ययः कस्मात् विहितः उत्तरपदस्य अवयवीभूया इति वदति तर्हि कप्रत्ययः गोमच्छब्दात् विहितः बहुगोमच्छब्दात् तु नास्ति खलु उत्तरपदस्य अवयवः अयं खलु स्वयं ग्रन्थकारः वदति उत्तरपदस्य अवयवीभूय प्रवर्तते इति तत्र किं समाधानं कस्य अवयवो वा भवतु विधानं तु विशिष्टादेव अस्ति अवयव अयं यः कप्रत्ययः अन्ते श्रूयमाणः गोमच्छब्दस्यैव अवयवः परन्तु कस्मात् विहितः विशिष्ट समासादेव विहितः विशिष्टादेव विहितः इति कृत्वा विशिष्टात् विहितः इति कृत्वा विशिष्टस्य तद्धितान्तत्वमस्ति तद्धितान्तत्वात् प्रातिपदिकत्वमस्ति प्रातिपदिकत्वात् सुब्लुकि कृते बहु गोमत् का इति वर्तते इदानीम् अयं तद्धितान्तः तस्मात् तद्धितान्तत्वेपि तस्य विशिष्टात् सुप्रत्यय प्रातिपदिकसंज्ञा अस्ति चेदपि विशिष्टात् प्रातिपदिकसंज्ञा न सुबुत्पत्तिः न क्रियते कपं पृथक् कृत्वा बहु गोमच्छब्दस्य समाससंज्ञा क्रियते समाससंज्ञां कृत्वा बहु गोमच्छब्दस्य पुनः प्रातिपदिकसंज्ञा क्रियते प्रातिपदिकसंज्ञां कृत्वा समासान्तत्वात् विशिष्टस्य समासग्रहणेन गृह्यते तस्मात् कप्रत्ययान्तात् पुनः प्रत्ययः उत्पद्यते इति स्थितिरस्ति अयं ग्रन्थः किञ्चित् क्लिष्टः यथा श्रुतार्थः न ग्राह्यः नाम कप्रत्ययः भवताम् अन्ततो गत्वा कप्रत्ययादेव भवति अत एव अत्र शब्दरत्नग्रन्थे महान् विचारः कृतः मूलकारस्यापि अभिमतं नास्ति इति ज्ञायते कुतः स्वयमेव वस्तुतस्तु इति पक्षमारभ्य पक्षान्तरं वदति अत्र पक्षद्वयं वक्तव्यम् इति दीक्षितानाम् इयं शैली वर्तते ग्रन्थकर्तुः शैली खलु अवगन्तव्या प्रातः उक्तं खलु मया किं नियमशास्त्राणां विधिमुखेन प्रवृत्तिः निषेधमुखेन प्रवृत्तिः इति पक्षद्वयं स्वीकर्तव्यम् एवं सर्वत्र बहुत्र स्थले अन्यत् पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति पक्षद्वयम् इति सर्वत्र शब्दरत्नकारः किं वदति अत्र पक्षद्वयं नास्ति उभयोरः एक एव पक्षः स्वीकर्तव्यः इति शैल्या शब्दरत्नग्रन्थः गच्छति सुब्लिकि तद्धितान्तत्वात् सुब्लिकि अस्याः मनोरमायाः पङ्क्तेः अर्थस्तु शब्दरत्नपठनेनैव अवगम्यते सामान्यतः मनोरमाग्रन्थेन तु अत्र अभिप्रायः सुतरां नावगम्यते पठामः तद् श्वः प्रातः प्रथमम् इमम् अंशम् इदं भवतां बुद्धिस्थमस्ति इति कृत्वा इदं पूर्वं पठन्तु किम् अत्र समासान्तविषये शब्दरत्नकारः किं वदति इत्यालोच्य अग्रे गम्यते सम्यक् भवति ज्ञापग्रहणं किं तस्मात् अन्तरङ्गादपि तद्धितात् प्राक् ज्ञापोः प्रवृत्त्यर्थं ज्ञापग्रहणमिति स्थितम् तत्र यत्र आरब्धं तत्र उपसंहारः कर्तव्यः मध्ये बहुगोमत्का इत्यत्र क्लेशः आगतः तत्र दोषः क्लेशस्तु वारितः क्लेशे वारिते पूर्वं यत् ज्ञापनं कृतं तत् सुष्ठु एव इति निगमनं कृतम् अनन्तरं किमस्ति अत्र शब्दरत्नग्रन्थः बहु अस्ति पश्यन्तु यत् बाहुः आग्रहणं स्पष्टार्थमिति तदनेन प्रत्युक्तम् नाम हरदत्तेन पदमञ्जरीकारेण हरदत्तेन तु सूत्रे लोहिना मया उक्तं खलु नसामि वचने लोहितिका लोहिनिका इत्यत्र रूपद्वयं तु हरदत्तोऽपि वाञ्छति कुतः तत्र लोहितान्मणो इति वार्तिकमस्ति वार्तिकं न सूत्रमस्ति इति कृत्वा किं भवति लोहिनिका लोहितिका इति रूपद्वयं तु इष्यते इति सर्वसम्मतम् आर्यशब्दात् कन्प्रत्ययविधायकं शास्त्रं तु नास्ति नसामि वचने इति वक्ष्यमाणज्ञापनं तु हरदत्तः न वदति दीक्षित एव वदति इति कृत्वा आर्यशब्दे एकमेव रूपं वाञ्छति इति कृत्वा आर्यिका आर्यका इति रूपद्वयं हरदत्तो न वाञ्छति यदा हार्यिका आर्यका इति रूपद्वयं नास्ति तर्हि आबन्तस्य प्रयोजनं किमपि नास्ति आबन्तस्य प्रयोजनम् आर्यिका आर्यका इति रूपद्वयं वक्तव्यं तत्र यदि कन्प्रत्ययविध आर्यशब्दात् कन्प्रत्ययविधायकं शास्त्रं नास्ति इति चिन्त्यते
नास्ति इति चिन्त्यते तर्हि तत्र आर्यका इति प्रयोजनं भवता प्रदर्शयितुं न शक्यते। न प्रदर्शयितुं शक्यते चेत् फलं नास्ति इत्यागतं। तर्हि सूत्रे आग्रहणं न कर्तव्यम् इति हरदत्तेन उक्तं। तदनेन प्रत्युक्तम्। अनेन प्रत्युक्तं नाम नसामि वचने इत्यत्र ज्ञापयिष्यमाणः कनः अत्रापि रूपद्वयं सिद्ध्यति इति यतः मया व्याख्यातम्। अतः अनेन हरदत्तग्रन्थः प्रत्युक्तो वेदितव्यः इति दीक्षितः आग्रहणं स्पष्टार्थम् इति येन हरदत्तेन उक्तं तदीयग्रन्थस्य खण्डनं जातम्। वस्तुतस्तु ज्ञापोर्ग्रहणं मास्तु सुबन्तात् तद्धितोत्पत्तिरिति निष्कर्षः सुपः प्रागेव ज्ञापौ प्रवर्तेते स्वार्थादिप्रयुक्तानां कार्याणां क्रमिकत्वस्वीकारादित्यवधेयम्। वस्तुतः इदं ज्ञापनं नापेक्षते। कुतः? सूत्रे ज्ञाप्रातिपदिकादित्यत्र प्रातिपदिकादित्येव अधिकारसूत्रमस्तु। ज्ञापग्रहणं मास्त्वेव। ज्ञापग्रहणं नास्ति चेत् इदं स्यात्। भवतां यः ज्ञापकमुक्तं यावन्तात् तद्धितोत्पत्तिः यथा स्यात् ज्ञाभ्यां प्राङ् मा भूत् इति। यावन्तात् तद्धितोत्पत्तिः नास्ति। सुबन्तात् कुतः? तादृशी ज्ञावन्त पूर्वं ङी प्रत्ययः स्यात् अनन्तरं तद्धितप्रत्ययः स्यात् इत्येतदर्थमेव खलु ज्ञापग्रहणं कृतम्। अवश्यं तथैव भवति। कुतः? सुबन्तात् तद्धितोत्पत्तिरिति सिद्धान्तः। सुबन्तात् तद्धितोत्पत्तिरित्यस्य कः अर्थः? तथा नास्ति। सुबन्तात् तद्धितप्रत्ययः इत्यस्य यथाश्रुतार्थो न ग्राह्यः। सुबन्तात् तद्धितोत्पत्तिः इत्यस्य तद्धितविधा। तर्हि सुबन्तात् तद्धितोत्पत्तिश्चेत् प्रातिपदिकाधिकारेण विरोधः स्यात्। प्रातिपदिकाधिकारः पापञ्चमपरिसमाप्तेरधिकारः इत्युक्तं। पंचमाधिकारात् प्राक् तद्धिताधिकारोऽपि समाप्तः। तर्हि प्रातिपदिकाधिकारः अस्ति चेत् सुबन्ताधिकारः कथम् इत्युक्तौ तद्धितप्रत्ययाः सर्वेऽपि प्रातिपदिकादेव उत्पद्यन्ते, परन्तु मध्ये सुपाव्यवधानं सह्यते इत्यर्थः। सुबन्तात् नोत्पद्यन्ते, उत्पद्यन्ते तावत् प्रातिपदिकादेव मध्ये, परन्तु मध्ये सुपाव्यवधानं सह्यते। अस्य कोऽर्थः इत्युक्तौ स्वार्थद्रव्यलिङ्गसङ्ख्याकारकैः क्रमिकत्व नाम एभिः संस्कृतः एव शब्दः पदं भवति। इदं पदमेव पदान्तरेण पदान्तरार्थेन अन्वेतुं योग्यो भवति। नाम अन्वयः वक्तव्यश्चेत् स्वार्थे परिपूर्णं पदम् अर्थान्तरम् उपसङ्क्रामति। स्वयं तीर्णः परान् तारयति इति खलु न्यायः। स्वस्यैव सिद्धिर्नास्ति चेत् अन्येन सह अन्वयं प्राप्य कीदृशम् अर्थं ब्रूयात्? अस्य अन्वययोग्यता एव तदा सिद्ध्यति। इदं तद्धितेन तु अर्थविशेषः उच्यते। तद्धितेन तु प्रकृत्यर्थो नोच्यते। प्रकृत्यर्थापेक्षया विलक्षण एव अर्थः उच्यते। विलक्षणश्च कुत्सादिरूपः, कदाचित् अपत्यादिरूपः, कुत्सादिरूपः। तस्य अर्थस्य प्रतिपादनार्थम् अथवा तेन अर्थेन सह अस्य सम्बन्धार्थम् इदं प्रकृतिरूपं पदम् अवश्यं संस्कृतं भवेत्। संस्कृतं नाम स्वार्थ द्रव्य लिंग संख्या कारकैः एभिः पंचभिः धर्मैः पूर्णो भवेत्। परन्तु इदम् एभिः पंचभिः धर्मैः पूर्णः कदा भवति इत्युक्तौ पदं भवति चेदेव भवति। तत्र स्वार्थ द्रव्य लिंग मध्ये एव भवतां स्त्री प्रत्ययः आगतः। स्त्री प्रत्यये सत्ये तद्धितप्रत्ययार्थं तु किम् अपेक्षते? तद्धितप्रत्ययस्तु बाह्यः। तद्धितप्रत्ययः स्वार्थिको वा भवतु अत्यन्तस्वार्थिको वा भवतु, अयं शब्दः तेन अन्वेति इति वक्तुं किम् अपेक्षते? अयं शब्दः प्रथमं स्वार्थे परिपूर्णो भवेत्। अन्तरङ्गं कदा अदेव खलु तद् बहिरङ्गपरिभाषायाम् उच्यते खलु, स्वयम् उत्थाय पुरुषः किं करोति? स्वकीय देहादिकार्यमेव खलु प्रथमं करोति, अनन्तरम् अत्यन्तसन्निकृष्टं कार्यं करोति। शब्दः स्वकीयं कार्यं प्रथमं पश्यति, स्वकीये कार्ये आगच्छति लिङ्गप्रयुक्तं कार्यम्। अतः ङीवेव पूर्वं भवति, तद्धितप्रत्ययकार्यं तु बहिरङ्गमेव भवति इति कृत्वा
सुबन्तात् तद्धितोत्पत्तिः इति यतः सिद्धान्तः सुबन्ते सुबन्तकार्ये तृतीयस्तरे वर्तते लिङ्गं सुबन्तं तु पञ्चमे कार्ये वर्तते कारकप्रयुक्तं कार्यं खलु संख्या एवं कारकञ्च विभक्त्या बोद्धव्यं ततः प्रागेव लिङ्गं जातम् अतः लिङ्गप्रयुक्ते कार्ये सत्ये एव भवतां तत्र तद्धितप्रत्ययस्य प्रसङ्गः वर्तते इति कृत्वा किञ्च सुबन्तात् तद्धितोत्पत्तिः इति नियमानुसारेण यद्यपि प्रातिपदिकात् उत्पद्यते सुबन्तव्यवधानं तु अपेक्षते इत्यर्थः प्रातिपदिकात् सुपि कृते तद्व्यवधानं सोढ्वा तद्धितप्रत्ययः कर्तव्यः सुकरणार्थं भवतां किम् अपेक्षते पञ्चकज्ञानम् अपेक्षते पञ्चकज्ञाने लिङ्गमपि आगतम् अतः यदा लिङ्गज्ञानं जातं झटिति लिङ्गप्रयुक्तं कार्यमपि कर्तव्यम् अतः लिङ्गप्रयुक्ते कार्ये कृते अनन्तरमेव अस्य तद्धितप्रत्ययस्य को अर्थः इत्यादि चर्चा कर्तव्या इत्यस्ति कृत्वा ज्ञापकेन उक्तः अर्थः सुबन्तात् तद्धितोत्पत्तिः इति नियमानुसारेणैव लब्धः इति कृत्वा अत्र ज्ञापग्रहणेन यद् ज्ञापनमुक्तं तद् ज्ञापनं तु इष्यते सः अर्थस्तु इष्यते तदर्थबोधनार्थं तु ज्ञापग्रहणं नापेक्षते तदभावेपि सः अर्थः प्रसिद्ध्यति इति दीक्षितानाम् आशयः अत्र एते किं वदन्ति शब्दरत्नकाराः न अत्र स्वार्थ अयम् अत्यन्तः सुबन्तात् तद्धितोत्पत्तिः इति नियमः वर्तते चेदपि सः सुबन्तात् तद्धितोत्पत्तिरिति नियमः सार्वत्रिको नास्ति कुतः अत्यन्तस्वार्थिकः इत्यस्य स्वार्थिकः इत्यस्य भेदो वक्तव्यः अयम् अत्यन्तस्वार्थिकः इति तदा एव भवति यदा अयं स्वार्थद्रव्यलिङ्गसंख्या स्वार्थे प्रविशति इति कृत्वा लिङ्गं तृतीयस्तरे अस्ति भवन्तः किं वदन्ति स्वार्थद्रव्यलिङ्गसंख्या कारकानन्तरं तद्धितार्थः इति परन्तु अयं तदन्तरं तद्धितार्थः चेत् अयम् अत्यन्तस्वार्थिकः कथं भविष्यति इति कृत्वा भवन्तः लिङ्गस्थाने तृतीयं स्थानं कल्पयन्ति तदपेक्षया प्रथमस्थाने एव इदम् आगतं किं स्वार्थः अत्यन्तस्वार्थिकः आगतः इति कृत्वा अत्यन्तस्वार्थिके विषये सुबन्तात् तद्धितोत्पत्तिरिति नियमः न सञ्चारणीयः यत्र पञ्चकापेक्षया अतिरिक्तः अर्थः यदा तद्धितेन उच्यते पूर्वमुक्तं खलु स्वार्थिकप्रत्यये कुत्सितः इत्याद्यर्थाः पञ्चकापेक्षया अतिरिक्तः अर्थः येन तद्धितप्रत्ययेन द्योत्यते तत्रैव सुबन्तात् तद्धितोत्पत्तिरिति नियमः यत्र तु पञ्चकापेक्षया अतिरिक्तः अर्थः तद्धितप्रत्ययेन न द्योत्यते तत्र सुबन्तात् तद्धितोत्पत्तिरिति नियमः नास्ति इति कृत्वा अयम् अत्यन्त प्रथमकक्ष्यायामेव आगच्छति अतः प्रथमकक्ष्या इदमेव पूर्वं स्यात् तर्हि ज्ञापकम् अपेक्षते एव इति मनोरमा दीक्षित किं शब्दरत्नकारस्य अभिप्रायः एतावता मह्यं प्रदत्तः विषयः समाप्तः अस्मिन्नेव सन्दर्भे अहम् अत्र विषयः आरब्धः इति कृत्वा समासान्तविषये एव विषयं समापयामः तत् पूर्वम् एकः कः विचारः आरब्धः अकृते एव समासे अलौकिके प्रक्रियावाक्ये एव उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इत्यत्र शब्दरत्नं पश्यन्तु ञप्रसङ्गात् अकृते एव इति इदञ्च गोस्त्रियोरपिति सूत्रे भाष्ये स्पष्टम् किम् समासान्तः प्रवर्तते इति वक्ष्यमाणत्वात् इति उक्तं कुत्र वक्ष्यते इति कुत्र मूले पङ्क्तिं पठतु अकृत एव समासे अलौकिकप्रक्रियावाक्ये एव उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति वक्ष्यमाणत्वात् अकृते तदेव वदति खलु कुत्र वक्ष्यमाणत्वात् इत्युक्तौ मया मनोरमाकारेण तु समासान्ताः इति सूत्रविचारः यदा क्रियते तदा अहं व्यवस्थापयामि इति स्वयं वदति तदा किमर्थमुच्यते इदानीमेव चिन्तयामः भूता विरुद्धभाषणं क्रियते चेत् आज उसका सामना आज ही करेंगे तदा एवं तेन किं कृतम् इदानीं न भाषयामि अहम् अग्रे वक्ष्यामि अवीभाव प्रकरणे समासान्ताः इति सूत्रम् आगमिष्यति तस्मिन् सूत्रप्रकरणे सूत्रसन्दर्भे अहम् उत्तरपदस्य अवयवो वा समासस्य अवयवो वा उभयोरवयवो वा इत्यादि विचारं करिष्यामि तत्र
अयं तत्र विचार्यते इत्युक्तं तदा शब्दरत्नकारः वदति इदानीमेव भाषयामः इति अकृते एवेति इदं च गोस्त्रियोरुपिति सूत्रे भाष्ये स्पष्टम् समासान्ताः इत्यत्र तादर्थ्यात् ताच्छब्दम् इति तत्र भाष्यम् समासान्ताः नाम समासाय इदं समासार्थः मया उक्तं खलु अन्तशब्दः समीपवरः तादर्थ्यात् ताच्छब्दम् इति तत्र भाष्यम् तादर्थ्यम् इत्यनेन समासाय यत् अर्थं विशिष्टे मनोरमाकारेण तु अर्थः अर्थं सम्यगेव स्वीकृतः कीदृशः अलौकिकी समासान्तप्रत्ययः कुत्र प्रवर्तते मूलं मम मुखं किमर्थं पश्यति समासे अकृतेः एव समासे अलौकिके प्रक्रियावाक्ये इत्युक्तं समासान्तप्रत्ययः कुत्र प्रवर्तते इति तेन उक्तम् अलौकिके प्रक्रियावाक्ये इति इदं भवता कथमुच्यते इत्युक्तौ दीक्षितैर्नोच्यते भाष्यकारैरेव उक्तं गोस्त्रियोरुपसर्जनस्य इति भाष्ये तैः किम् उक्तं समासान्ताः इत्यत्र तादर्थ्यात् ताच्छब्दम् समासाय यद्वाक्यं तत् अवगतं वा समासार्थं यद्वाक्यं तत्र समासान्ताः इत्यत्र समासशब्देन समासाय यद्वाक्यं तत् समासशब्देन उच्यते समासाय किं वाक्यम् अलौकिकप्रक्रियावाक्यमेव इति कृत्वा समासान्ताः इति सूत्रेणैव अलौकिके विग्रहवाक्ये अयं समासान्तप्रत्ययो भवति इति ज्ञायते इति भाष्यकारेणेव व्याख्यातम् अवगतं वा समासान्ताः इत्यत्र तादर्थ्यात् ताच्छब्दम् ताच्छब्दं नाम समासान्ताः इत्यत्र समासशब्दः समासाय इत्यस्मिन् अर्थे यत् समासाय तदर्थम् इत्यर्थः भो लक्षणया विग्रहवाक्यं न समासस्य अन्तः समासान्तः इत्येव अर्थः तत्र समासशब्दस्य समासार्थवाक्ये लक्षण अवगतं वा विग्रहवाक्यं पृथक् न वक्तव्यं भाष्यवाक्यं तस्य विग्रहवाक्यः तादर्थ्यात् अस्य वा तादर्थ्यात् समासार्थाय तदर्थं तादर्थ्यं तदर्थस्य भावः तादर्थ्यं तादर्थ्यात् तादर्थ्यं तच्छब्देन समासः स्वीकर्तव्यः समासार्थं यत् नाम समासार्थं किम् अलौकिकं विग्रहवाक्यं न अलौकिकं विग्रहवाक्यं समासस्तु तत्रैव भवति तत्तु निश्चितं समासार्थं यत् तस्मिन् अर्थे अयं समासशब्दः कुत्र समासान्ताः इत्यत्र समासशब्दः तादर्थ्यात् ताच्छब्दम् अस्मिन् सूत्रे विद्यमान समासशब्दः तादर्थ्यपरः इति तद्वाक्यपरः इत्यर्थः तादर्थ्यात् ताच्छब्दम् इति तत्र भाष्यम् तस्यैव अर्थविवरणं करोति अलौकिके प्रक्रियवाक्ये एव इत्यस्य प्रवर्तते इत्यनेन अन्वयः इति नाम मूलस्यैव प्रथमं योजनां कृतवान् मूले अकृते एव समासे अलौकिके विग्रहवाक्ये एव अलौकिके विग्रहवाक्ये एव समासान्तः प्रवर्तते इत्यत्र इदं मनोरमाकारः स्वकीयबुद्ध्या नोक्तवान् भाष्यकारैरेव गोस्त्रियोरुपसर्जनस्य इत्यत्र समासान्ताः इति विषयं स्वीकृत्य तादर्थ्यात् ताच्छब्दम् इति यतः उक्तम् अत्र समासान्ताः इति सूत्रे सूत्रगत समासपदेन समासार्थं यद्वाक्यं तत् स्वीकर्तव्यं तत् अलौकिकं विग्रहवाक्यमेव भवति इति कृत्वा तदाधारेण मनोरमाकारेण एवं व्याख्यातम् इत्युक्तम् परन्तु कुत्र विरोधः पश्यन्तु अर्थमेव स्वीकरोति तावता नागतं खलु प्रत्यक्षरं गच्छति अतएव सम्यक् पठनीयम् अलौकिके विग्रहवाक्ये इत्येतावत्पर्यन्तमेव शब्दरत्नकारेण व्याख्यातम् अतएव किं पदं तादर्थ्यात् ताच्छब्दमिति तत्र भाष्यम् अलौकिके प्रक्रियावाक्ये एव इत्यस्य प्रवर्तते इत्यत्र अन्वयः अलौकिके विग्रहवाक्ये उत्तरपदस्य अवयवी भूया इत्यंशं मा योजयतु इति शिक्षयति तदेव वक्ष्यति भुञ्जानस्य का रुचि अवश्यम् आगमिष्यति अग्रे विरोधः स्वयमेव उत्पादयति खलु अलौकिके प्रक्रियावाक्ये एव इत्यस्य प्रवर्तते इत्यनेन अन्वयः क्व प्रवर्तते उत्तरपदस्येति
अनन्तरमिति शेषः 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 नाम शेषपदस्य अर्थः ज्ञायते वा अत्र शेषपदस्य उत्थानन्यर्थः न तद् योजनीयम् इत्यर्थः एतादृशस्थले इति शेषः इति यदा वदति अनन्तरं पश्यन्तु इदानीं शब्दरत्नकारस्य क्लेशः कः इत्युक्तौ तदीयवाक्यैः स्वकीयः अभिप्रायः आविष्कर्तव्यः मनोरम शब्दरत्नकारस्य इयं शैली वर्तते सः मूलकारः किम् उक्तवान् प्रक्रियावाक्ये एव अलौकिके प्रक्रियावाक्ये एव अलौकिकप्रक्रियावाक्ये एव उत्तरपदं भवति खलु उत्तरपदस्य अवयवीभूय प्रवर्तते इति मूलकारेण तर्हि अलौकिकप्रक्रियावाक्ये इति पदं कुत्र अन्वेति उत्तरपदस्य इत्यत्र अन्वेति मूलकारेण तत् व्याख्यात्रा तथा न योजितम् अलौकिके प्रक्रियावाक्ये समासान्तः प्रवर्तते उत्तरपदस्य अवयवीभूय न अलौकिके विग्रहवाक्ये उत्तरपदस्य अनन्तरं समासस्य अवयवीभूय प्रवर्तते इति तत्रैव अक्षराणि योजयति नाम तेन स्वाभिप्रायः मूलपङ्क्तितः आनयति मम उत्तरपदस्य अवयवो न भवति समासस्तु विशिष्टस्यैव अवयवो भवति इति अन्तः इति सूत्रभाष्य पर्यालोचनया अवगम्यते अतः किं कृतवान् अतएव खलु अत्र शब्दरत्नग्रन्थः बहु क्लिष्टो नास्ति मया ह्यः अपि उक्तं खलु शब्दरत्नकारस्य इदमपि दायित्वमस्ति मूलपङ्क्तेः अपि योजना कर्तव्या स्वाभिप्रायोऽपि आविष्कर्तव्यः तदर्थं किं करोति अन्वयांशे व्यत्यासं करोति मूलकारेण तु अलौकिके प्रक्रियावाक्ये उत्तरपद सामान्यतः तथैव पठन्तु अलौकिके प्रक्रियावाक्यम् अलौकिके प्रक्रियावाक्ये उत्तरपदं किञ्चित् उत्तरपदस्य अवयवः इति अयं कथं योजयति अलौकिके विग्रहवाक्ये प्रवर्तिते इति पर्यन्तं ममापि सम्मतं गोस्त्रियोरुपसर्जनस्य इत्यस्मिन् भाष्ये तादर्थ्यात् ताच्छब्दमिति कृत्वा तावत्पर्यन्तम् अङ्गीकरोमि परन्तु अलौकिके विग्रहवाक्ये समासान्तः प्रवर्तते सः समासान्तः कुत्र प्रवर्तते उत्तरपदस्य अवयवीभूय न उत्तरपदस्य अनन्तरं समासस्य तदेव पश्यन्तु अलौकिके प्रक्रियावाक्ये एव इत्यस्य प्रवर्तते इत्यत्र अन्वयः अलौकिके विग्रहवाक्ये इत्यस्य उत्तरपदस्य इत्यत्र अन्वयो नास्ति अलौकिके प्रक्रियावाक्ये इत्यस्य प्रवर्तते इत्यनेन्वयः क्व प्रवर्तते तत्राह उत्तरपदस्येति अनन्तरमिति शेषः अवयवीभूय इत्यस्य प्रक्रियावाक्यस्य इत्यर्थः उत्तरपदस्य अवयवो न अलौकिक विग्रहवाक्यस्य उत्तरपदस्य अनन्तरम् अलौकिक प्रक्रियावाक्यस्य अवयवीभूय समासान्तः प्रवर्तते मूलोक्तः अर्थः सम्पूर्णः परिवर्तितः मूलकारः किं वदति उत्तरपदस्य अवयवः इति अयं किं वदति अनन्तरमिति एकं पदं योजयतु अनन्तरम् इति योजयित्वा उत्तरपदस्य अनन्तरं अलौकिक प्रक्रियावाक्यस्य अवयवीभूय अयं समासान्तः प्रवर्तते इति उक्तं खलु अस्य साक्षात् खण्डने अधिकारो नास्ति व्याख्यानं करोति खलु मूलपङ्क्तितः एव अयमर्थः आनेयः इति प्रयासं करोति अलौकिके प्रक्रियावाक्ये एव इत्यस्य प्रवर्तते इत्यनेन अन्वयः क्व प्रवर्तते तत्राह अनन्तरमिति शेषः अवयवीभूय इत्यस्य प्रक्रियावाक्यस्य इत्यादिः इत्यादिः इत्युच्यते चेत् तद् योजनीयमित्यर्थः शेषः इत्युक्तौ अनन्तरं योजनीयम् इत्यादि नाम आदौ इदं योजनीयमित्यर्थः प्रक्रियावाक्यस्य उत्तरपदानन्तरं प्रक्रियावाक्यस्य अवयवीभूय अलौकिकप्रक्रियावाक्यस्य अवयवीभूय समासान्तः प्रवर्तते अन्ततो गत्वा तेन किं विवक्षितम् उत्तरपदस्य अवयवो न समासस्यैव अयम् अवयवः इति वक्तव्यं परन्तु व्याख्यानं खलु स्वतन्त्रव्याख्यानं नास्ति अतः करोति किमर्थं दीक्षितोक्तमेव स्वीकरोतु व्याख्यानं किमर्थं परिवर्त्यते इत्युक्तौ स्वयं वदति अनन्तरमिति शेषः अवयवीभूय इत्यस्य प्रक्रियावाक्यस्य इत्यादिः एतत् स्वरूपकथनम् अवयवत्वे प्रमाणमाह समासान्त इति कुत्र समासान्तः समासान्तः प्रवर्तते इति तच्छब्दवाच्यत्वादिति भावः अस्य अर्थस्तु पूर्वमेव उक्तः तादर्थ्यात् ताच्छब्द्यम् इत्यनेन उक्त एव समासस्यैव अन्तावयवः इति तु इदानीं भवदभिमतः अर्थः
गोस्त्रियोरुपसर्जनस्य इत्यत्र इत्यस्मात् भाष्यात् तु अर्थः एव अंशः गृह्यते। किं तादर्थ्यात् ताच्छव्यम् अलौकिके विग्रहवाक्ये समासान्तः प्रवर्तते इत्यत्रैव तद्भाष्यम्। तद्भाष्यं स्वीकृत्य भवन्तः किं कृतवन्तः तस्मात् अर्थं स्वीकृत्य उत्तरपदस्य अवयवीभूय प्रवर्तते इति योजयन्ति खलु। तत् कुतो न सङ्गच्छते तस्य वाक्यस्य मया अनन्तरमिति शेषः प्रक्रियावाक्यस्य इति आदिः इति किमर्थं युक्तम् उक्तम् इत्युक्तौ अन्तः इति सूत्रे भाष्यम् एतद् भाष्य पर्यालोचनार्थं केवलम् इदं भाष्यं न एतद् भाष्यं शब्दरत्नकारस्य अयं विशेषः ज्ञायते खलु। अनेन 18 वारं भाष्यं पठितम् इति प्रसिद्धिरस्ति। 18 वार भाष्यपठनेन भाष्यस्य एकदेशयुक्तिः सिद्धान्तयुक्तिः इति विभागं सम्यक् करोति इति स्थितिरस्ति। इतरेषां तत्र तादृशी गतिर्नास्ति। भाष्यम् उभय भाष्ये किमस्ति भाष्यं तु शिष्याणां पाठार्थम् एवं छात्राः उपविष्टाः भाष्यकारः यं प्रश्नं यादृशं प्रश्नं पृच्छति तस्य समाधानं वदति। ह्यः उक्तं तदेव खलु कौमुदीकारेणापि तथैव शिक्षितं। प्रश्नः यादृशः प्रश्नो भवति तदनुसारेण समाधानम् उक्तवान्। वस्तुतः स्त्रीप्रत्ययेचानुपसर्जनेन इत्यस्य अर्थो वक्तव्यः तस्य अर्थस्तु नोक्तः। इदानीं सिद्धान्तः कः इति अग्रे तु वदति अन्य समाधानान्तरं वदति। इदानीम् अयं परस्परं विरोधः भाति चेत् इदानीं पठितुः अयं परिश्रमः। अतः नागेशादयः बहुवारं 18 वारं भाष्यं पठित्वा अयम् इदम् एकदेशी भाष्यम् इदं सिद्धान्ति भाष्यं विवेकं कर्तुं समर्थाः। अतः ते इदानीं विवेकं कृत्वा केवलं गोस्त्रियोरुपसर्जनस्य इति भाष्यं तद्भाष्यमात्रपर्यालोचनया नावगन्तव्यम्। इतरभाष्यपर्यालोचनया समासान्तः इति सूत्रभाष्यपर्यालोचना संपूर्ण एतत् सम्बन्धी यत्र भाष्ये यत्र यत्र विचारः कृतः तत् सर्वस्यापि विचारे सति यः अर्थः यः अर्थः सिद्धो भवति सः खलु सिद्धान्ततया स्वीकर्तव्यः इत्यभिप्रायेण अत्र सूत्रार्थं योजयन्ति। कालः समाप्तः महोदय। निमेषद्वयम्। अन्तः इति सूत्रे भाष्ये स्पष्टम्। अत्र अरुचिबीजं तु समासार्थवाक्यस्य अन्तः इति गोस्त्रियोरिति सूत्रभाष्यस्य च वाच्यार्थविरोधः न हि सुब्रहितं समासार्थं किन्तु तद्विशिष्टमेव किञ्च ततः पूर्वम् इदम् अनन्तरं कपि इत्यादिकं विचारः इदानीं प्रायः आचार्यः आगतः इति कृत्वा श्वः प्रायः अस्माकं मनोरमा पाठः समाप्तः प्रायः सम्पूर्णं समाप्तं। सः यद् दत्तं तत् समाप्तं। सः शब्दरत्नग्रन्थः पठ्यते। इदानीं श्वः अयं विरोधः कुतः आगतः अन्तः इति सूत्रभाष्यपर्यालोचनया गोस्त्रियोरिति सूत्रस्य भाष्यं कथं ज्ञातव्यम्। इदानीं नागेशः सम्यक् शिक्षयति। भाष्ये विरोधः प्रतीयते चेत् कस्मात् भाष्यात् किं भाष्यं स्वीकर्तव्यं तद्भाष्यानुसारेण इतरद् भाष्यं कथं व्याख्येयम् इति अस्मिन् ग्रन्थे शिक्षयति। अन्तः इति सूत्रभाष्यपर्यालोचनया गोस्त्रियोरिति सूत्रस्थभाष्यं संस्करोति। तेन कश्चन अर्थः निश्चयः तदनुसारेणेव अत्र अर्थः वक्तव्यः इति व्यवस्थाप्यते। श्वः इदं पठामः। अयं रमणीयः विचारः बहु सम्यक् भवति।